ताज़ा तरीन अपलोड्स की नोटिफिकेशन हासिल करने के लिए हमारे चैनल को सब्सक्राइब करें और साथ में दिए गए घंटी के निशान को दबाना ना भूलें। न चचाल तथास्थान दवज्ञास्मितलेलया आसन्नम चैव जग्राह ग्राहन् मधुसूदनः जघान जानुन कुक्षो विषाण ग्रहणाचलम् तस्य दर्प बलं भङ्क्त्वा गृहीतस्य विषाणयो अपेटयज्जरितश्च कण्ठं क्लिन्नमिवाम्बरम् उत्पाट्य शृङ्गमेकं तु तेने वेताटयत्ततः ममारस महादैत्यो मुखाच्छोणितमुद्वहन् तुष्टुबुर्मुनिहते तस्मिन् दैत्ये गोपा जनार्दनम् जम्बे हते सहस्राक्षं पुरा देवगणा यथा। इति श्रीविष्णुपुराणे पंचमे अंशे चतुर्दशोऽध्यायः। अथ पंचदशोऽध्यायः। कंस का श्री कृष्ण को बुलाने के लिए अक्रूर को भेजना। श्री पराशर उवाच ककुजमत्ते हते रिष्टे धेनुके विनिपातिते प्रलम्बेन धनं नीते धृते गोवर्धनाचले दमिते कालयेनागे भगने तुंगद्रुमद्वये हतायां पूतनायां च शकटे परिवर्तिते कंसाय नारद प्राह यथा वृत्तमनुक्रमात् यशोदा देवकी गर्भ परिवृत्याद्यशेषतः श्रुत्वा तत्सकलं कंसो नारदादेव दर्शनात् वसुदेवं प्रति ददा कोपं चक्रे सुदुर्मतिः सोते कोपादुपालभ्य सर्व यादव संसदे जगर्ह यादवश्चैव कार्यं च चिन्तयत् यावन्न बलमारूढो रामकृष्णो सुबालकौ तावदेव मया वद्यावसाध्यो रूढयौवनो चाणूरोऽत्र महावीर्यो मुष्टिकश्च महाबलः एताभ्यां मल्लयुद्धेन मारयिष्यामि दुर्मते धनुर्महायोगाभ्याजेनानीयतो व्रजात् यथा तथा यतेष्यामि यास्येते संशयं यथा श्वफलातनयं शूरा मक्रूरं यदपुङ्गवम् तयोरानयनार्थाय प्रेषयिष्यामि गोकुलम् वृन्दावनचरं घोरं मादेक्षामि च केशिनम् तत्रैवासवति बलात् स्तावभोघातयिष्यते गजकुवलया पीडो मत्तकासामिह गतौ घातयिष्यति वा गोपो वसुदेवस्तुतावुभौ। श्रीपराशर उवाच इत्यालोच्य स दुष्टात्मा कंसो रामजनार्दनौ हन्तुं कृतमतिर्वीरा वक्रूरं वाक्यमब्रवीत्। कंस उवाच भो भो दानपते वाक्यं क्रियतां प्रीतये मम इतः स्यन्दनमारुह्य गम्यतां नन्दगोकुलम् वसुदेवसुतौ तत्र विष्णुरंसा समुद्भव नाशाय किल सम्भूतो मम दुष्टो प्रवर्धतः धनुर्महो ममाप्यत्र चतुर्दश्यां भविष्यति आनयो भवता गत्वा मल्लयुद्धाय तत्रतौ चाणूरमुष्टिकौ मल्लो नियुद्धा कुशलौ मम ताभ्यां सह नयो युध्यं सर्वलोकोऽत्र पश्यतु गजकुवलया पेडो महामात्र प्रचोदितः सवाहनिष्यते पापो वसुदेवात्मजो शिशु तौ हत्वा वसुदेवं च नन्दगोपं च दुर्मतिं हनिष्ये पितरं चैनं उग्रसेनं सुदुर्मतिं ततस्त समस्तगोपानां गोधन्याखिलान्यहं वित्तं चापहरिष्यामि दुष्टानां वद्वैषिणाम् त्वामृते यादवाश्चेते द्विषो दानपते मम एतेषां च वदायाहं यतिस्थेनुक्रमात् ततः तदा निष्कण्टकं सर्वं राज्यमेतत् यादवं प्रासादिष्ये त्वया तस्मान् प्रीत्ये वीरं गम्यताम् यथा च माहि संसर्पिर्दधे चाप्युपहार्य वै गोपा समानयन्त्वासु यथा वाच्यस्तयाचते। श्रीपराशर उवाच इत्याज्ञप्त्यस्तदा क्रूरो महाभागवतो द्विजा प्रीतिमान् भवत्कृष्ण स्वोद्रक्ष्यामेति सत्वरः तथेत्युक्त्वा च राजानं रथमारुह्य शोभनं निश्चक्राम तथा पुर्या मथुराया मधुप्रियः। इति श्रीविष्णुपुराणे पंचमे अंशे पंचदशोऽध्यायः। अथ षोडशोऽध्यायः। केशिवध। श्रीपराशर उवाच केशि चापि बलोदग्र कंसदूत प्रचोदितः कृष्णस्य निधनाकाङ्क्षी वृन्दावनमुपागमत् सखुरक्षत भूपृष्ठ सटेक्षापि दुताम्बुदः द्रुतविक्रान्त चन्द्रार्क मार्गो गोपानुपाद्रवत् तस्य हेषित शब्देन गोपालादैत्यवाजिनः गोप्यश्च भयसंविघ्न गोविन्दं शरणं ययौ त्राहि त्राहीति गोविन्द श्रुत्वा तेषां ततो वचः सतो य जलदध्वान गम्भीरमिदमुक्तवान् अलं त्रासेन गोपाल केशिन किं भयातुरे भवद्भिर्गोपजातेयर्वीरवीर्यं विलोप्यते किमनेनाल्पसारेण हेषिटापोपकारेण
देते या बलवानेन बलगता दुष्टवाजिना ये हि दुष्ट कृष्णो हम पुष्णस्त्वेव पिनाकधृक् पातयिष्यामि दशवान् वदनाखिलदांसवः इत्युक्त्वा स्फोट्य गोविन्द केचिन सम्मुखं ययौ बिभ्रतास्यश्च सोऽप्येन दैते यस्व उपाद्रवत् बाहुमा भोगिनं कृत्वा मुखे तस्या जनार्दनं प्रवेशयामास तदा केशिनो दुष्टवाजिनः केशिनो वदने तेन विशता कृष्णबाहुना शातिता दशनापेतो सिताभ्रावयवा इव कृष्णस्यापवृधे बाहो केशदेहगतो द्विजा विनाशाय यथा व्याधेरासम्भूतेरुपेक्षितः विपाटितोष्टो बहुलं सफेनं रुदिरं वमन् सोक्षिणे विव्रते चक्रे विशिष्टे मुक्तबन्धने जगानधरणिं पादे शक्रिन्मूर्णं सुमृत्सिजन् स्वेदात्र गात्र संस्थान्त निर्यत्सत्नो भवत्तदा व्याधितास्या महारन्ध्र सोऽसुर कृष्णबाहुना निपातितो द्विधा भूमो वैद्युतेन यथा द्रुमः द्विपादे पृष्ठपश्चार्धे श्रवणे काक्षिणस्तिके केशिनस्ते द्विधा भूते शकले द्वे विरेजतो हत्वा तु केशिनं कृष्णो गोपालर्मुदिते वृतः अनायस्ततनुस्वस्थो हंसस्तत्रैव तस्थिवान् ततो गोप्यश्च गोपाश्च हते केशनि विस्मिताः तुष्टवो पुण्डरीकाक्ष मनुराग मनोरमम् अथन हन्तर्हितो विप्र नारदो जलति स्थितः केशिनं निहतं दृष्ट्वा हर्ष निर्भरमानसः साधु साधु जगन्नाथं लीलया यदच्युतः निहतोऽयं त्वया केशे केलेशदस्त्रि दिवोकसम् योद्धोत्सुको अमत्यर्थं नरवाजे महाहवम् अभूतपूर्वमन्यत्र द्रष्टुं स्वर्गादिह गतः कर्माण्यत्रावतारे ते कृतानि मधुसूदनम् यानि तैर्विस्मितं चेतस्तोषमेतेन मे गतम् तुरङ्गस्यास्य शक्रोऽपि कृष्णदेवाश्च पिब्यते धुतकेसरजालस्य हेशतो भ्राविलोकिनः यस्मात् त्वयेष दुष्टात्मा हता केशे जनार्दनः तस्मात् केशव नाम्ना त्वं लोके ख्यातो भविष्यसि स्वस्त्यस्याते गमिष्यामि कंसयुद्धे धुना पुनः परश्वोऽहं समेष्यामि त्वया केशिनिषूदनः उग्रसेन सुते कंसे सानुगे विनिपातिते भारावतार कर्ता त्वं पृथिव्यां पृथिवीधरः तत्रानेक प्रकाराणि युद्धानि पृथिवीक्षितां द्रष्टव्यानि मया युष्मत् प्रणीतानि जनार्दनः सोऽहं यास्यामि गोविन्द देवकार्यं महत्कृतम् त्वयैव विदितं सर्वं स्वस्तितेस्तु व्रजाम्यहम् नारदे तु गते कृष्ण सह गोपे सभाजितः विवेश गोकुलं गोपे नेत्रपानैकभाजनम् इति श्री विष्णुपुराणे पंचमे अंशे षोडशोऽध्यायः अथ सप्तदशोऽध्यायः अक्रूर जी की गोकुल यात्रा। श्री पराशर उवाच अक्रूरोपे विनिष्क्रम्य सन्दनेनाशुगामिना कृष्ण संदर्शनाकांक्षी प्रयो नंद गोकुलम् चिन्तयामास चाक्रूरो नास्ति धन्यस्तरो मया योऽहमंशावतीर्णस्य मुखं द्रक्ष्यामि चक्रिणः अद्य मे सफलं जन्म सुप्रभाता भवन्निशा यदुन्निद्दावक्त्राक्षं विष्णुर्द्रक्ष्याम्यहं मुखं पापं हरति यत्पुंसां स्मृतं संकल्पनामयं तत्पुण्डरीकनयनं विष्णुर्द्रक्ष्याम्यहं मुखं विनिर्जग्मुमयो देवा वेदाङ्गान्यखिलानि च द्रक्ष्यामि तत्परं धाम धाम्नं भगवतो मुखं यज्ञेषु यज्ञपुरुषा पुरुषे पुरुषोत्तमः युज्यते योऽखिलाधारस्तं द्रक्ष्यामि जगत्पतिम् इष्ट्वा यमिन्द्रो यज्ञानां श्वेतानामरराजताम् अवापतमनन्तादिमहं द्रक्ष्यामि केशवम् न ब्रह्मानेन्द्र रुद्राश्वे स्वादित्या मरुद्गणा यस्य स्वरूपं जानन्ते प्रत्यक्षं याति मे हरिः सर्वात्मा सर्वविस्सर्व सर्वभूतेष्वस्थितः यो यचिन्तोऽव्ययो व्यापी स वक्ष्यति मया सह मत्स्यकूर्म वराहश्व सिंहरूपादिविस्थितम् चकार जगतो योजा सोद्यमां प्रलपिष्यते साम्प्रतं च जगत्स्वामी कार्यमात्मा हृदि स्थितं कर्तुं मनुष्यतां प्राप्त स्वेच्छया देहदृग्व्ययः योऽनन्ता पृथिवीं धत्ते शेखरस्थिति संस्थितां सोऽवतीर्णो जगत्यर्थे मामक्रूरेति वक्ष्यते पितृपुत्र सुहृद्भ्रातृ मातृबन्धु मयीमिमां यन्मायां नालमुत्तर्तुं जगत्तस्मै नमो नमः तरत्यविद्यां विदतां हृदयस्मिन्नवेशिते योगमायामयेयाय तस्मै विद्यात्मने नमः यज्ञभिर्यज्ञपुरुषो वासुदेवश्च सात्वते वेदान्तवेदिभिर्विष्णु प्रोच्यते यो नतोऽस्मितं यथा यत्र जगद्धात्रे धातुः तत्प्रतिष्ठितं
सदसत्तेन सत्येन मध्यसो यातु सौम्यताम् स्मृते सकल कल्याणं भाजनं यत्र जायते पुरुषंस्तमजं नित्यं व्रजामि शरणं हरिं। श्रीपराशर उवाच इत्थं संचित्य यन विष्णुं भक्तिनम्रमानसः अक्रूरो गोकुलं प्राप्त किञ्चित् सूर्ये विराजते। स ददर्श तदा कृष्ण मादावादोहने गवाम् वत्समद्य गतं फुल्ल नीलोत्पलदलच्छविं प्रफुल्ल पद्मपत्राक्षं श्रीवत्सङ्कितवक्षसम् प्रलम्ब बाहुमाया मतुङ्गोरगस्थलमुन्नसम् सविलासस्मिताधारं बिभ्राणं मुखपङ्कजं तुङ्गरक्तनखं पद्भ्यां धरण्यां सुप्रतिष्ठितं बिभ्राणं वासुसे पीते वन्यपुष्प विभूषितं सेन्दुनीलाचलाभं तं सिताम्भोजवतंसकं हंसकुन्देन्दुधवलं नीलाम्बरधरं द्विजा तस्यानुबलभद्रं च ददर्श यदुनन्दनं प्रांशुमुत्तुङ्गपावंसं विकासे मुखपङ्कजं मेघमाला परिवृत्तं कैलासाद्रिमिवापरं तौ दृष्ट्वा विकसद्वक्त्र सरोजसा महामतिः पुलकाञ्चित् सर्वाङ्ग तदा क्रूरो भवन मुने। तदेतत्परमं धाम तदेतत्परमं पदं भगवद्वासुदेवांसो द्विधायोऽयं व्यवस्थितः साफल्यमक्षुण्णयुगमेतदत्र दृष्टे जगद्धातर्यतामुच्चे अप्यङ्गमेतद् भगवत्प्रसादा तदङ्गसङ्गे फलवन् मम स्यात् अप्येष पृष्ठे मम हस्तपद्मं करिष्यते श्रीमदनन्तमूर्तिं यस्याङ्गुले स्पर्शपःखिलाद्ये रवाप्यवदे सिद्धिरपास्तदोषा येनाग्निविद्युद्विरमस्मृहाला करालमृत्युग्रमचेतकक्रं चक्रं घृता दैत्यपतिर्हतानि दैत्याङ्गनाना नयनाञ्जनानि यत्राम्बुविन्यस्तबलिर्मनोज्ञा न वापि भोगान् वसुधातलस्थ तथा मरत्वं तदशाधिपत्वं मनवन्तरं पूर्णमपेश शत्रुम् अप्येष मां कंसपरिग्रहेण दोषास्पदे भूतमदोषदुष्टं कर्तावमानोपहृतं धिगस्तु तज्जन्म यत्साधु बहिष्कृतस्य ज्ञानात्मकस्यामलसत्त्वराशे रपेतदोषस्य सदा स्फुटस्य किं वा जगत्यत्र समस्तपुंसा अज्ञातमस्याद्हृदि स्थितस्य तस्मादहं भक्तिविनम्रचेता व्रजामि सर्वेश्वरमेश्वराणाम् अंशावतारं पुरुषोत्तमस्य ह्यनाति मध्यान्त्यमजस्य विष्णोः। इति श्रीविष्णुपुराणे पंचमे अंशे सप्तदशोऽध्यायः। अथ अष्टादशोऽध्यायः। भगवान का मथुरा को प्रस्थान, गोपियों की विरह कथा और अक्रूर जी का मोह। श्री पराशर उवाच चिन्तयन्निति गोविन्दमुपगम्य स यादवः अक्रूरोस्मेति चरणो न नाम शिरसा हरेः सोऽप्येनं ध्वजभक्त्राब्ज कृतचिह्नेन पाणिना संस्पृश्य पृश्च प्रेत्या सुगाढं परिष्वस्तजे तदसंवन्दनो तेन यथावद् बलकेशव तथा प्रविष्टो संहृष्टोत्तमादायात्ममन्दिरम् सहताभ्यां तदा क्रूर कृतसंवन्दनान्तिकः भुक्तभोजो यथा न्यायं मा च चक्षे ततस्तयो यथा निर्भर्तितस्तेन कंसेन नकदुन्दुभे यथा च देवकी देवी दानवेन दुरात्मना उग्रसेने यथा कंस स दुरात्मा च वर्तते यं चैवार्थं समुद्देश्य कंसेन तु विसर्जितः तत्सर्वं विस्तरात् श्रुत्वा भगवान् देवकी सुतः उवाचाखिलमप्येतद् ज्ञातं दानपते मया करिष्ये तन्महाभाग यद् पौत्रापितं मतं विचिन्ता नान्यथेतत्ते विधिं कंसं हतं मया अहं रामश्च मथुरां श्रोयास्यावसत्वया गोपवृद्धा तया सन्ते ह्यादयापायनं बहु निषेयं नियतां वैरा न चिन्तां कर्तुमर्हसि त्रिराभ्यन्तरे कंसं निहनिष्यामि सानुगम्। पराशर उवाच समादिश्य ततो गोपा न क्रूरोऽपि च केशवः समश्वास बलभद्रश्च नन्दगोपगृहे ततः प्रभाते विमले कृष्णरामो महद्युते अक्रूरेण समम गन्तुम् उद्यमो मथुरां पुरीं दृष्ट्वा गोपे जनशास्त्रश्लघ्यद्बलबाहुकः निःश्वासात् दुःखार्थ प्राह चेदं परस्परम् मथुरां प्राप्य गोविन्द कथं गोकुलमिष्यति नगरस्त्रीकलालाप मधुश्रोश्रेण पास्यति विलासवाक्यपानेषु नागरीणां कृतास्पदम् चित्तमस्य कथं भूयो ग्राम्य गोपेषु यास्यति सारं समस्त गोष्ठस्य विधिना हरता हरिम् प्रदतं गोपयेत्सु निर्गृणेन दुरात्मना भावगर्भस्मितं वाक्यं विलाससलिला गतिः नागरेणामतीवेतत् कटाक्षेक्षितमेव च
ग्राम्यो हरिरयं तासां विलास निकटिर्युतः भवतीनां पुनः पार्श्वकया युक्त्या समेष्यते एषे स रथमारुह्य मथुरां याति केशवम् क्रूरेण क्रूरणेनात्र निर्घृणेन प्रतारितः किं न वेति नृशंसोऽयम् अनुरागः परं जनम् येनैव वक्षणोर्लादं नात्यनन्यत्र नो हरिम् एष रामेण सहिता प्रत्यायन्त निर्घृणः रथमारुह्य गोविन्दस्त्वयस्तामर्ष्य वारणे गुरुणामग्रतो वक्तुं किं ब्रवीषि न क्षमम् गुरव किं करिष्यन्ते दग्धानां विरहाग्निना नन्दगोपमुखा गोपा गन्तुमेते समुद्यता नोद्यामं कुरुते कश्चित् गोविन्द विनिवर्तने सुप्रभात्या रजनी मथुरावासि योषिताम् पास्यन्तश्च्युत वक्त्राब्जं यासां नेत्रालिपङ्कयः धन्यास्ते पथि ये कृष्ण मितो यान्त्यन्निवारिताः उद्वहिष्यन्ति पश्यन्तः स्वसेदं पुलकञ्चितम् मथुरा नगरे पौरानयनानां महोत्सवः गोविन्दावयवैर्दृष्टे रते वाद्या भविष्यते को नु स्वप्नस्य भाग्यभिर्दृष्टस्ताभिरथोक्षजम् विस्तारकान्तिनयना याद्रक्ष्यन्त निवारिताः अहो गोपे जनस्यास्य दर्शयित्वा महानिधिम् उत्कृण्णाद्य नेत्राणि विधिना करुणात्मना अनुरागेण शैथिल्यमस्मासु विजिते हरौ शैथिल्यमुपयान्त्यासु करेषु वलयान्यपि अक्रूराक्रूर हृदय शीघ्रं प्रेरयते हयान् एवमाता तु योत्सेत्सु कृपा कस्य न जायते एष कृष्णरथस्योच्चे चक्रेणानुरिक्षताम् दूरीभूतो हरिर्येन सोपरेरुण न लक्ष्यसे श्रीपराशर उवाच इत्येवमतिता हृदय गोपे जननिरीक्षतः तत्याज वज्रभूभागं सह रामेण केशवः गच्छन्तो जनश्वासेन रथेन यमुना तटम् प्राप्ता मध्याह्नसमये रामक्रूर जनार्दन अथाह कृष्णमक्रूरो भवद्भ्यां तावदास्यताम् यावत् करोमि कालिन्द्या अन्यकार्हणमसंवसे श्रीपराशर उवाच तथेत्युक्तस्ततस्नातस्वाचन्तस्थ महामतिः दध्यो ब्रह्म परं विप्रा प्रविष्टो यमुना जले फणासहस्रमालाढ्यं बलभद्रं ददर्श सः कुन्दमालाङ्गमुने पद्मपत्रायते क्षणम् वृतं वास्वकिरं वाद्यर्महद्भिपवनाशिभे संस्तूयमानमुद्गन्ध्वेन् वनमाला विभूषितं ददानमासिते वस्त्रे चारुरूपावतंसकम् चारुकुण्डलिनं भान्तमन्तर्जलतले स्थितं तस्योत्सङ्गे घनश्याम माताम्रायतलोचनं चतुर्बाहुमुदाराङ्गं चक्राद्यायुधभूषणं पीते वसानं वसने चित्रमाल्योप्यशोभितं शक्रचापडितन्मालान् विचित्रमिव तोदयम् श्रीवत्सवक्षसं चारु स्फुरन् मकरकुण्डलं ददर्श कृष्णमक्लिष्टं पुण्डरीकावतंसकम् सनन्दनाद्यैर्मुनिभिः सिद्धयोगैरकल्मषे सञ्चित्यमानं तत्रस्त्रनास्याग्रस्तलोचने बलकृष्णो तथा क्रूर प्रत्यभिज्ञाय विस्मितः अचिन्तयथात्रिग्रं कथमात्रा गताविति विवक्षोस्तम्भयामास वाचं तस्या जनार्दनः ततो निष्क्रम्य सलिलाद्रथमभ्यागतः पुनः ददर्श तत्र चेवोभौ रथस्योपरि निष्ठितो रामकृष्णो यथा पूर्वं मनुष्या वपुषान्वितो निमग्नश्च पुनस्तो यो ददर्श च तथैवतो संस्तूयमानो गन्धर्वे मुनिसिद्धं महोरगे ततो विज्ञात सद्भाव स तु दानपतिस्तदा तुष्टाव सर्वविज्ञानमयमच्युतमीश्वरम् अक्रूर उवाच सन्मात्ररूपिणे चिन्त्य महिम्ने परमात्मने व्यापिनेरैकरूपे कस्तु स्वरूपाय नमो नमः सर्वरूपाय ते चिन्त्य हविर्भूताय ते नमः नमो विज्ञानपाराय पराय प्रकृते प्रभो भूतात्मा चेन्द्रियात्मा च प्रधानात्मा तथा भवान् आत्मा च परमात्मा च त्वमेक पञ्चदस्थितः प्रसीद सर्वसर्वात्मक्षराक्षरमजेश्वरः ब्रह्म विष्णु शिवाख्याभे कल्पनाभिरुतेरितः अनाख्येय स्वरूपात्मम् अनाख्येय प्रयोजनः अनाख्येयाभिधानत्वं नतोऽस्मि परमेश्वरः न यत्र नाथ विद्यन्ते नाम जात्यादिकल्पना तद ब्रह्म परमं नित्यं मविकारी भवानजः न कल्पनामृतीर्थस्य सर्वस्याधिकमो यतः ततः कृष्णाच्युतानन्तर्विष्णुसंज्ञाभिरेड्यते सर्वास्थात्वमज विकल्पनाभिरेते देवाद्यैर्भवति हि येरन्तविश्वम् विश्वात्मा त्वमिति विकारहीनमेतत् सर्वस्मिन् हि भवतोऽस्ति किञ्चिदन्यत् त्वं ब्रह्मा पशुपतिर्रजमापि धाता धाता त्वं त्रिदशपते समीरणोऽग्निः
तोयोषु धनपतिरन्त्यकस्त्वमेको भिन्नार्थे जगद्भिप्पासि शक्तिभेदये विश्वं भवान् सति सूर्यगवस्तिरूपो विश्वेशते गुणमयो यमत प्रपञ्च रूपं परं सैति वाचमकक्षरं य ज्ञानात्मने सतसते प्रणतोऽस्मि तस्मै ॐ नमो वासुदेवाय नमः संकर्षणाय च प्रद्युम्नाय नमस्तुभ्यं अनिरुद्धाय ते नमः इति श्रीविष्णुपुराणे पंचमे अंशे अष्टादशोऽध्यायः। अथ एकोनविंशतितमोऽध्यायः। भगवान का मथुरा प्रवेश, रजकवध तथा माली पर कृपा करना। श्री पराशर उवाच एवमन्तर्जले विष्णुमविष्टूय स यादवः अर्चयामास सर्वेशं धूपपुष्पैर्मनोमये परित्यक्त्यान् विषयो मनस्तत्र निवेश्य स ब्रह्मभूते चिरं स्थित्वा विरराम समाधितः कृतकृत्याव्यमात्मानं मन्यमानो महामतिः आजगाम रथं भूयो निर्गम्य यमुनाम्बसः ददर्श रामकृष्णो स यथा पूर्वमवस्थितौ विस्मिताक्षर तदा क्रूरस्तं च कृष्णोऽभ्यभाषत। श्रीकृष्ण उवाच नूनं ते दृष्टमाश्चर्यम् अक्रूरा यमुना जले विस्मयोत्फुल्लनयनो भवान् संलक्ष्यते यतः। अक्रूर उवाच अन्तर्जले यदाश्चर्यं दृष्टं तत्र मयाच्युतं ततत्रापि हि पश्यामि मूर्तिमत्पुरतस्थितं जगदेतन्महाश्चर्यं रूपं यस्य महात्मनः तेनाश्चर्यपरेणाहं भवता कृष्णसङ्गतः तत्किमेतेन मथुरां यास्यामो मधुसूदन बिभेमेकंसा दिग्जन्म परपिण्डोपजीविनाम् इत्युक्त्वा चोदयामास साहाय्यान् वातरं हसः सम्प्राप्तश्चापि सायाह्ने सोऽक्रूरो मथुरां पुरीं विलोक्य मथुरां कृष्ण रामं चाह स यादवः पदभ्यां यातं महावीरो रथेनेको विशाम्यहम् गन्तव्यं वसुदेवस्य नो भवद्भ्यां तथा गृहम् युवयोर्हे कृते वृद्धः स कंसेन निरस्यते। श्रीपराशर उवाच इत्युक्त्वा प्रविवेशात सोऽक्रूरो मथुरापुरीं प्रविष्टो रामकृष्णोश्च राजमार्गमुपागतौ स्त्रीभिर्नैश्च सानन्दं लोचनैरपि निवीक्षितौ जग्मतुर्लीलया वीरो मत्तो बालगजाविव भ्रममाणो ततो दृष्ट्वा रजकं रङ्गकारकम् अयाचेतं स्वरूपाणि वसांसि रुचिरान्वितौ कंसस्य रजकसोऽथ प्रसादारूढविस्मयः अहो नाक्षेप वाक्यानि ग्राहोच्चे रामकेशव ततस्तलप्रहारेण कृष्णस्तस्य दुरात्मनः पातयामास रोषेण रजकस्य शिरो भुवे हत्वा दाय च वस्त्राणि पीतनीलाम्बरौ ततः कृष्णरामो मुदायुक्तो मालाकारगृहं गतौ विकासनेत्रयुगलौ मालाकारो ते विस्मितः एतो कस्य सुतो यातो मैत्रेयः चिन्तयत्तदा पीतनीलाम्बरधरौ तौ दृष्ट्वातिमनोहरौ सतर्कयामास तदा भुवं देवावुपागतौ विकासे मुखपद्माभ्यां ताभ्यां पुष्पाणि याचितः भुवं विष्टभ्य हस्ताभ्यां पस्पर्श शिरसा महिं प्रसाद परमो नाथो मम गेहमुपागतौ धन्योऽहमचर्यमशिष्याहम् इत्याहं तौ माल्यजीविनः तथा प्रविष्टवदनस्तयो पुष्पाणि कामतः चारुण्येतान्यथेतानि प्रददौ दासा प्रलोभयन् पुनः पुनः प्रणम्यो भो मालाकारौ नरोत्तमौ ददौ पुष्पाणि चारूणि गन्धवत्यमलानि च मालाकाराय कृष्णोऽपि प्रसन्ना प्रददौ वरान् श्रेष्ठा मत्संश्रया भद्रं न कदाचित् त्यजिष्यते बलः निर्णते सौम्या धनः निरथापि वा यावद्दिनानि यावच्च न निश्यस्यति सन्ततिः भुक्त्वा च विपुलान् भोगास्तमन्ते मत्प्रसादतः ममानुस्मरणं प्राप्य दिव्यं लोकमवाप्स्यसे धर्मे मनस्थिते भद्र सर्वकालं भविष्यते युष्मत्सन्ततिजातानां दीर्घमायुर्भविष्यति नोपसर्गादिकं दोषं युष्मत्सन्ततिसम्भवः अवाप्स्यसि महाभागा यावत् सूर्यो भविष्यति। श्रीपराशर उवाच इत्युक्त्वा तद्गृहात् कृष्णो बलदेवः सहायवान् निर्जगाम मुनिश्रेष्ठः मालाकारेण पूजितः इति श्रीविष्णुपुराणे पंचमे अंशे एकोनविंशतितमोऽध्यायः। अथ विंशतितमोऽध्यायः। कुब्जा पर कृपा, धनुर्भंग, कुबलयापीड़ और चाणूरादि मल्लों का नाश तथा कंसवध। श्रीपराशर उवाच राजमार्गे तथा कृष्ण स्थानुलेपन भाजनम्
ददर्श कुब्जा मायान्ते नवयौवनगोचराम् तामाह ललितं कृष्ण कस्येदमनुलेपनम् भवत्या नीयते सत्यं वन्दे देवरलोचने सकामेनैव सा प्रोक्ता सानुरागा हरिं प्रति प्राह सा ललितं कुब्जा तद्दर्शन बलात्कृता कान्त जानासे कंसेन विनियोजिताम् नैकवक्रेति विख्याता मनुलेपन कर्मणि नान्यपिष्टं हि कंसस्य प्रीतये ह्यनुलेपनम् भवाम्यहमतेवास्य प्रसादाधनभाजनम् श्रीकृष्ण उवाच सुगन्धामेतदाब्जाहं रुचिरं रुचिरानने आवयोर्गात्र सदृशं दीयतामनुलेपनम् श्रीपराशर उवाच श्रुत्वेतदाह सा कुब्जा गृह्यतामिति सादरम् अनुलेपनं च प्रददौ गात्रयोग्यम् अथो भयो भक्तिच्छेदानुलिप्ताङ्गौ ततस्तो पुरुषर्षभो सिन्धुचापो व्यराजेतां सतकृष्ण विवाभुवो ततस्तां चिबुके शौरिरुल्लापनविधानवित् उत्पाट्यालोलयामासा द्वयङ्गेलनग्निना चकर सम्पदभ्यां च तदारित्कुज्जं केशवो नयत् ततः सा ऋतुजा प्राप्ता योषितामभवत्वरा चिचाल सलिलं प्राह प्रेम गर्भभरामलम् वस्त्रे प्रगृह्य गोविन्दं मम गृह व्रजेति वै एवमुक्तस्तया शौरे रामस्यालोक्य चाननम् प्रहस्य कुब्जां तामाह नेकवक्राम्य निन्दिताम् अस्यासे भवते गेहम् इति तां प्रहसन् हरिः वससर्जा जह सोचे रामस्यालोक्य चाननम् भक्तिभेदानुलिप्ताङ्गो नीलपीताम्बरोतुतौ धनुशाला ततो यातो चित्रमाल्योपशोभितौ अयागं तद्धनुरत्नं ताभ्यां पृष्ठेस्तु रक्षिबे आख्याते सहसा कृष्णो गृहीत्वा पूरयद्धनुः तथा पूरयता तेन भज्यमानं बलाद्धनुः चकार सुमहच्छब्दं मथुरायेन पूरिता अनुयुक्तो ततोस्तोतु भग्ने धनुषि रक्षिबे रक्षसैन्यं निहत्योभो विश्रान्तो कामुकालयात् अक्रूरागम वृत्तान्तमुपलभ्य महत्तनुः भग्नं श्रुत्वा च कंसोऽपि प्राह चाणूरमुष्टिको कंस उवाच गोपालधारको प्राप्तो भवद्भ्यां तु माग्रतः मल्लयुद्धेन हन्तव्यो मम प्राणहरो हितौ नियुद्धे तद्विनाशेन भवद्भ्यां तोषितो ययं दास्यामे भतन् कामान्यन् अन्या तथे महाबलिः न्यायतो वापि भवद्भ्यां तौ ममाहितौ हन्तव्यो तदवधाद्राज्यं सामान्यं वां भविष्यति इत्यादिस्य च तौ मल्लो ततश्चाहूय हस्तिपम् प्रोवाचस्त्वेतया मल्ला समाजद्वारि कुञ्जरः स्थाप्य कुवलया पीडस्तेन तौ गोपदारकौ घातनीयो नियुद्धाय रङ्गद्वारमपागतौ तमज्ञाप्य दृष्ट्वा च सर्वान् मञ्चानुपस्कृतान् आसन्नमरणं कंसा सूर्योदयमुदीक्षितः तथा समस्तमञ्चेषु नगरस्थ तदा जनः राजमञ्चेषु चारूढः सह भृत्येन राधिपा मल्लप्राश्निकवर्गश्च रङ्गमध्य समीपगः कृतः कंसेन कंसोऽपि तुङ्गमञ्चे व्यवस्थितः अन्तः पुराणमञ्चात्थ तथान्ये परिकल्पिताः अन्ये च वारमुख्यानां मान्ये नागरयोषिताम् नन्दगोपादयो गोपा मञ्चे स्ववनिष्वस्थिता अक्रूरवसुदेवो च मञ्च प्राप्ते व्यवस्थितौ नागेरयोषितां मध्ये देवकी पुत्रगर्धिनी अन्तकालेऽपि पुत्रस्य द्रक्ष्यामीति मुखं स्थिता वाद्यमानेषु तौर्येषु चाणूरे चापि बलगते हाहाकार परे लोके ह्यावस्फोटे मुष्टिके एष दशन्ततो वीरो बलभद्र जनार्दनो गोपवेशधरो बालो रथङ्गद्वारमुपागतौ तथा कुवलया पीडो महामात्र प्रचोदितः अभ्यधावत वेगेन हन्तम गोपकुमारकौ हाहाकारो महञ्जज्ञे रङ्गमध्ये द्विजोत्तमः बलदेवोऽनुजं दृष्ट्वा वचनं चेदमब्रवीत् हन्तव्यो हि महाभाग नागोऽयं शत्रुचोदितः इत्युक्त सोऽग्रजेनाथ बलदेवेन वै द्विजा सिंहनादं ततश्चक्रे माधव परवीरः करेण करमानिश्च तस्य केशेन शोद्धनः भ्रामयामास तं शौरे रेवात समं बले एषोऽपि सर्वजगतां बाललीलानुसारतः क्रीडित्वा सुचिरं कृष्ण करदन्त पदान्तरे उत्पाट्य वामदन्तं तो दक्षिणेनैव पाणिना ताडयामास यन्तारं तस्याच्छीतवता शिरः दक्षिणं दन्तमुत्पाट्य बलभद्रोऽपि दक्षिणात् सरोशस्तेन पार्श्वस्थान् गजपालन पोथयत् ततस्तोऽप्नुक्त वेगेन रोहिणेय महाबलः जगान वामपादेन मस्तके हस्तिनमरुषा स्वपपातः तस्तेन बलभद्रेण लीलया सहस्राक्षेण वज्रेण ताडित पर्वतो यथा हत्वा कुवलया पेडं हस्त्यारोह प्रचोदितं मदाश्रिग्नो लुप्ताङ्गो हस्तिदन्त वरायुधौ
मृगमध्ये तथा सिंहो गर्वलीला विलोकिनो प्रविष्टो सुमहारंग बलभद्र जनार्दनो हाहाकारो महाञ्जज्ञे महारंगे त्वनन्तरं कृष्णोऽयं बलभद्रोऽयम् इति लोकस्य विस्मयः सोऽयं येन हता घोरा पूतना बालघातिनी क्षिप्तं तु शकटं येन भग्नो तु यमलार्जुनो सोऽयं यः कालियं नागं ममर्दारुह्य बालकः धृतो गोवर्धनो येन सप्तरात्रं महागिरिः अरिष्टो धेनुककेशे लीलयेव महात्मना निहता येन दुर्वृत्ता दृश्यता मे ससुच्युतः अयं चास्य महाबाहुर्बलभद्रोग्रतोग्रजः प्रयाति लीलया योषिन् मनोनयनदन्दनः अयं स कथ्यते प्राज्ञे पुराणार्थ विशारदे गोपालो यादवं वंशमग्नमभ्युरदृश्यते अयं हि सर्वलोकस्य विष्णुरखिलजन्मनः अवतीर्णो महीमंसो नूनं भारभरो भुवः इत्येवं वर्णिते पौरे रामे कृष्णे च दक्षिणात् उस्ततापदैवक्या स्नेहस्नुस्तुपयोधरम् महोत्सवमिवासाद्य पुत्रानन विलोकनात् युवेव वसुदेवो भूतविहायाभ्यागतां जराम् विस्तारिताक्ष युगलो राजन्तापुरयोषितां नगरस्त्री समूहश्च द्रष्टुं न विररामतम् सख्या पश्यतः कृष्ण मुखमत्यरुणिक्षरम् गजयुद्धकृताया स स्वेदाम्बुककणिक्षितम् विकासे सरदम्भोजामवश्या जलक्षितम् परिभूय स्थितं जन्म सफलं क्रियतां दृशः श्रीवत्साङ्गं महाधाम बालस्तेत्तविलोक्यताम् विपक्ष क्षपिणं वक्षो भुजयुग्मं च भामिनि किं न पश्यसि दुग्धेन्दो मृणालधवलाकृतिम् बलभद्रमिमं नीला परिधानमुपागतम् बलगतामुष्टिकेनैव चाणूरेण च सखी क्रीडतो बलभद्रस्य हरिर्हास्यं विलोक्यताम् सख्या पश्यत चाणूरं नियुद्धार्थमयं हरिः समपैते न सन्त्यत्र किं वृद्धा मुक्तकारिणः क्व यौवनो मुखेद्भूता सुकुमारस्तनुर्हरिः क्व वज्रकठिनाद्भोगा शरीरोऽयं महासुरः इमो सुललितेऽङ्गे वर्तते नवयौवनौ दैत्ययमल्लाश्चाणूरा प्रमुखास्त्वयि दारुणा नियुद्धा प्रश्निकानां तु महानेश प्रतिक्रमः यद्बाला बालिनोर्युद्धं मध्यस्थे समुपेक्षते श्रीपराशर उवाच इत्थं पुरस्त्रिलोकस्य वदतश्चालयन् भुवम् भवगलभं बद्धगच्छोऽन्तर्जनस्य भगवान् हरिः बलभद्रोऽपि च स्फोट्य भवलाल्गलितं तथा पदे पदे तथा भूमिर्यन्न शीर्णं तदद्भुतम् चाणूरेण तथा कृष्णो युधे मितविक्रमः नियुद्धकुशलो दैत्यो बलभद्रेण मुष्टिकः सन्निपातावधूतैस्तु चाणूरेण समं हरिः प्रक्षेपणे मुष्टिभिश्च कीलवज्रनिपातनै पादोद्भूते प्रमुष्टेस्तत् युद्धमपुन्महत् अशस्त्रमतिघोरं तत् तयोर्युद्धं सुदारुणम् बालप्राणविनिष्पाद्यं समाजोत्सवसान्निधौ यावद्यावच्च चाणूरो युधे हरिणा सह प्राणहानिमवापाङ्ग्रां तावत्तावल्पवाल्भवम् कृष्णोऽपि युधे तेन लीलयैव जगन्मयः स्वेदाच्चालयता कोपान् निजशेखरकेसरम् बालक्षयं विवृद्धिं च दृष्ट्वा चाणूरकृष्णयो वारयामास तूर्याणि कंसकोपपरायणः मृदङ्गादितूर्येषु प्रतिषिद्धेषु तत्क्षणात् स्वे सङ्गतान्यवाद्यन्तं देवतूर्यान्यकेष्टकसः जय गोविन्द चाणूरं जहि केशवदानवम् अन्तर्धानगता देवस्तमोचूरर्ति हर्षिता चारुणेन चिरं काल क्रीडित्वा मधुसूदनः उत्थाप्य भ्रामयामास तद्वदाय कृतोद्यमः भ्रामयित्वा शतगुणं दैत्यमल्लममित्रजित् भूमावस्फोटयामास गगने गजजीवितं भूमावस्फोटितस्तेन चाणूरा शतधाभवत् रक्तस्राव महापङ्कं चकार च तथा भुवम् बलदेवोऽपि तत्कालं मुष्टिकेन महाबलः युधे दैत्यमल्लेन चाणूरेण यथा हरिः सोऽपेनं मुष्टिना मूर्ध्नि वक्षस्याहत्य जानुना पातयित्वा धरापृष्ठे निष्पिपेश गतायुषम् कृष्णस्तोषलकं भूयो मल्लराजं महाबलम् वाममुष्टिप्रहाणेन पातयामास भूतले चाणूर्णे निहते मल्ले मुष्टिके विनिपातिते नीते क्षयं तोषलके सर्वे मल्ला प्रदुद्रुवुः भवल्गस्तु ततोस्तुरङ्गे कृष्णसङ्कर्षणा बभौ समानवयसो गोपान् बलादाकृश्य हर्षितौ कंसोपेकोपरक्ता च प्रहाचोर्विपद्गात्मनान् गोपावेतो समज्जोग्ना निष्क्राम्येत्तां बलादितः नन्दोपे गृह्यतां पापो निर्गलैरायसेरिह अवृद्धार्हेण दण्डेन वसुदेवोऽपि बध्यताम् बलगन्ते गोपकृष्णेन ये चेमे सहिता पुरः गावो निगृह्यतामेषां यच्चास्ति वसु किञ्चन
एवमाज्ञापयन्तस्तु प्रहस्य मधुसूदनः उत्पुलरायुयतं मञ्चं कंसं जग्राह वेगतः केशे स्वाकृष्टविगलत् किरीटमवनीतले स कंसं पातयामास तस्योपरि पपात च अशेष जगदाधार गुरुणा पततोपरि कृष्णेन त्याजिता प्राणान् उग्रसेनात्मजो नृपः मृतस्य केशेषु तदा गृहीत्वा मधुसूदनः चकर्ष देहं कंसस्य रङ्गमध्ये महाबलः गौरवेणाति महता परिघातेन कृष्यता कृता कंसस्य देहेन वेगेनैव महम्भसः कंसे गृहीते कृष्णेन तद्भ्राताभ्यागतो रुषा सुमाले बलभद्रेण लीलयैव निपातितः ततो हाहाकृतं सर्वमासीत् तदङ्ग्रमण्डलम् अवज्ञाहतं दृष्ट्वा कृष्णेन मथुरेश्वरम् कृष्णोऽपि वसुदेवस्य पादौ जग्राह सत्वरः देवक्याश्च महाबाहुर्बलदेव सहायवान् उत्थाप्य वसुदेवस्तं देवकी च जनार्दनम् स्मृतजन्मोक्तवचनो तावेव प्रणतुस्थितौ श्रीवसुदेव उवाच प्रसीदतां दत्तौ देवानां यो वरप्रभो तथा वयो प्रसादेन कृतोद्धारस्य केशव आराधितो यद् भगवान् भवतीर्यो गृहे मम दुर्वृत्तानदनार्थाय तेन सापावितं कुलम् त्वमन्तः सर्वभूतानां सर्वभूतमय स्थितः प्रवर्तेते समस्तास्मस्त्वत्तो भूत भविष्यति यज्ञस्त्वमिज्जसे चिन्त्या सर्वदेव मयाच्युत त्वमेव यज्ञयोष्टा च यज्जन्म परमेश्वरः समुद्भवस्य समस्तस्य जगदस्तं जनार्दनः सापन्नवं मम वनो यदेतत्त्वयि जायते देवक्याश्चात्मज प्रेत्या तदन्त्या विडम्बना त्वं कर्ता सर्वभूतानाम् अनादिनिधनो भवान् त्वं मानुष्यस्य कस्यैषा जिह्वा पुत्रेति वक्ष्यते जगदेतज्जगन्नाथ सम्भूतमखिलं यतः कया युक्त्या विना मायां सूक्ष्मता सम्भविष्यति यस्मिन् प्रतिष्ठितं सर्वं जगत्स्थावरजङ्गमम् स कोष्ठो सङ्गशयनो मानुषो जायते कथम् सा त्वं प्रसीद परमेश्वर पाहि विश्वम् अंसावतारकरणेन ममास्ति पुत्र आब्रह्मपादपमेह जगदेतदीशा त्वत्तो विमोहयसि किं पुरुषोत्तमस्मान् माया विमोहितदृशा तनयो ममेति कंसाद्वयं कृतमपास्तभयात् तीव्रम् नीतोऽसि गोकुलमराति भयाकुलेन वृद्धिं गतोऽसि मम नास्ति मम त्वमीशा कर्माणि रुद्रमरुदस्विशतक्रतो नाम साध्यानि यस्य न भवन्ति निरीक्षितानि त्वं विष्णुरेष जगतामुपकारहेतौ प्राप्तोऽसि न परिगतो विगतो हि मोहः इति श्रीविष्णुपुराणे पञ्चमे अंशे विंशोऽध्यायः अथ एकविंशतितमोऽध्यायः उग्रसेन का राज्याभिषेक तथा भगवान का विद्याध्ययन। श्री पराशर उवाच तो समुत्पन्न विज्ञानो भगवत्कर्म दर्शनात् देवकी वसुदेवो तो दृष्ट्वा मायां पुनर्हरिः मोहाय यदचक्रस्य वितरान स वैष्णवीम् उवाच चाम्बहेतात चिरादुत्कण्ठितेन मे भवन्तौ कंसभीतेन दृष्टो संकर्षणेन च कुर्वतां याति यः कालो माता पितरौरपूजनम् तत्खण्डमायुषो व्यर्थमसाधूनां हि जायते गुरुदेवद्विजातीनां माता पितरौश्च पूजनम् कुर्वतां सफलः कालो देहिनां तात जायते तच्छन्तव्यमिदं सर्वं मतिक्रमकृतं पितः कंसवीर्य प्रतापाभ्यां मावयो परवश्ययो। श्रीपराशर उवाच इत्युक्त्वाथ प्रणम्य भो यदो वृद्धानुनक्रमात् यथावद विभोज्याथ चक्रतो पौरमानदम् कंसपत्न्यस्ततः कंसं परिवार्य हतं भुवे विलेपुरमातरश्चास्य दुःखशोक परिप्लुता बहुप्रकारमत्यर्थं पश्चात्तापातुरो हरिः तासमस्वासयामास समस्त्वामाविलक्षणः उग्रसेनं ततो बन्धान् मुमोच मधुसूदनः अभ्यसिञ्चत् तदेवेनं निजराज्ये हतात्मजम् राज्येऽभिषिक्त कृष्णेन यदुसिंहस्य सुतस्य च चकार प्रेतकार्याणि ये चान्ये तत्र घातिता कृतोद्वोर्देहिकं चैनं सिंहासनगतं हरिः उवाचाज्ञापय विभो यत् कार्यम् अवशङ्कितः यया तेषा पदाद्वंशो यमार्जापे साम्प्रतं मयि भृत्यस्ते देवा न ज्ञापयतु किं नृपे। श्रीपराशर उवाच इत्युक्त्वा स्वस्मरद्वायो मा जगाम च दक्षिणात् उवाच चैन भगवान् केशव कार्यमानुषा गच्छेदं ब्रूहित्वा योत्वमलं गर्वेण वासव दीयतामुग्रसेनाया सुधर्मा भवता सभा कृष्णो ब्रवीति राजारः मे तद् ब्रह्ममनुत्तमम् सुधर्माख्या सभायुक्तमस्यां यदुभिरास्तुतम्। श्रीपराशर उवाच इत्युक्त्वा पवनो गत्वा सर्वमाह सचेपतिम्
ददौ सोऽपि सुधर्माख्यं सभां वायो पुरन्दरः वायुनाचारतां दिव्यां सभां ते यदपुङ्गवा बुभुजो सर्वरत्नाढ्यां गोविन्द भुज संश्रया विदिताखिल विज्ञान सर्वज्ञानमयावपि शिष्याचार्यक्रमं वीरो ख्यापयन्तो तदुत्तमो ततस्तासिन परिम्कास्यामविपन्ते पुरवासिनम् विद्यार्थं जग्मतुर्बालौ कृतोपनयनक्रमौ वेदाभ्यासकृत प्रेते सङ्कर्षण जनार्दनौ तस्य शिष्यत्वमभ्येता गुरुत्ववृत्तितो परो ददर्शन चक्रवीरास्त्वा वाचारमखले जने संहरस्य धनुर्वेदं संस्रमधीयताम् अहोरात्रा चतुष्षष्ट्यां तदभर्तुमभूद्विजः सान्दीपनि समाभाव्यं तयो कर्मातिमानुषम् विचिन्ततो तदा मेने प्राप्तो चन्द्रदिवाकरो संगाश्च चतुरो वेदान् सर्वशास्त्राणि चैव हि अस्त्रग्राममशेषं च प्रोक्तमात्रमवाप्यत ओचुरतो व्रियतां याते दातव्या गुरुदक्षिणा सोऽप्यतेन्द्रियमालोक्य तयो कर्म महामतिः अयाचत मृतं पुत्रं प्रभासे लावणार्णवे गृहीतास्त्रोतस्तोतो सार्घ्यं हस्तो महोदधे उवाच नाम या पुत्रो हस्तसान्दीपिनेरिति दैत्या पञ्चजनो नाम शङ्करूपस्थ बालकम् जग्राहयोऽस्ति सलिले ममैव सुरसूदनम् श्रीपराशर उवाच इत्युन्तर्जलं गत्वा हत्वा पञ्चजनं च तम् कृष्णो जग्राह तस्यास्ति प्रभुवं शङ्खमुत्तमम् यस्य नातेन दैत्यानां बलहानिर्नजायत देवानां बभ्रधे तेजो यात्य धर्मश्च संज्ञितम् तं पाञ्चजन्यमापूर्य गत्वा यमपुरं हरिः बलदेवश्च बलवान् जित्वा वैवस्वतं यमम् तं बालं यातना संस्तं यथा पूर्वं शरीरिणं पित्रे प्रदत्तवान् कृष्णो बलश्च बलिनां वरः मथुरां च पुनः प्राप्ता उग्रसेनेन पालितां प्रदिष्टपुरुषस्त्रीकां बुभो रामजनार्दनौ इति श्रीविष्णुपुराणे पञ्चमे अंशे एकविंशतितमोऽध्यायः। अथ 22तमोऽध्यायः। जरासन्ध की पराजय। श्रीपराशर उवाच जरासन्धसुते कंस उपयेमे महाबलः अस्तिं प्राप्तिं च मैत्रेय्या तयोर्भर्तृहरणं हरिं महाबलपरिवारौ मगधाधिपतिर्बले हन्तुमभ्याययो कोपा जरासन्धे सावदम् उपेत्य मथुरां सोऽथारुरोध मगधेश्वरः अच्छौहिणीभिः सैन्य त्रयोविंशतिभिर्वृतः निष्काम्यल्पपरिवारा भुवो रामजनार्दनो युधाते समं तस्य बलिनो बलिसैनिके ततो रामश्च कृष्णश्च मतिं चक्रोत्तरञ्जसा अयोधानां पुराणानां मादाने मुनिसत्तमा अनन्तरं हरिर्षाङ्गं तूर्णोच्चाक्षय सायकौ आकाशादागतो विप्र तथा कौमोदीयकी गदा हलं च बलभद्रस्य गगनादागतं महत् मनसो विमतं विप्र सुनन्दं मुसलं तथा ततो युद्धे पराजित्य ससैन्यं मगधाधिपं पुरीं विवसितोर्वीरात् बुभो रामजनार्दनौ जिते तस्मिन् सुदुर्वृत्ते जरासन्धे महामुनिं जीवमाने गते कृष्णस्तेना मान्यत न जितम् पुनरप्याजगामाता जरासन्धो बलान्वितः जितश्च रामकृष्णाभ्याम् अपक्रान्तो द्विजोत्तमः दशचाष्टौ च सङ्ग्रामा नववेत्यन्त दुर्मतः यदुभिर्मागधौ राजा चक्रे कृष्ण पुरोगमे सर्वेष्वतेषु युद्धेषु यादस्यैव पराजितः अपक्रान्तो जरासन्धः स्वल्पसैन्यबलाधिकः न तद्बलं यादवानां विजितं यदनेकशः तत्तु सन्निधिमाहात्म्यं विष्णोरंसस्य चक्रिणः मनुष्यधर्मशीलस्य लीला सा जगतीपते अस्त्राण्यनेकरूपाणि यदरातिषु मुञ्चते मनसैव जगत्सृष्टिं संहारं च करोति यः तस्यारेपक्षक्षपणे कियानुद्यम्य विस्तरः तथापि यो मनुष्याणां धर्मस्तमनुवर्तते कुर्वन् बलवता सन्देहीनर्युद्धं करोत्यसौ सामचोपप्रदानं च तथा भेदं च दर्शयन् करोति दण्डपातं च क्वचिदेव पलायनं मनुष्यदेहिनां चेष्टां मिथ्येवामनुवर्तते लीला जगत्पतेस्तस्य छन्दतः परिवर्तते इति श्रीविष्णुपुराणे पञ्चमे अंशे 22तमोऽध्यायः। अथ 23तमोऽध्यायः। द्वारका दुर्ग की रचना, काल यवन का भस्म होना तथा मुचुकंदकृत भगवत स्तुति। श्री पराशर उवाच गार्ग्यं गोष्ठ्यां त्यजंस्याल षण्ड इत्युक्तवान् द्विजा यदूनां सन्निधौ सर्वे जः सूर्यादवस्तता तथा कोपपरीतात्मा दक्षिणापतमित्यसा सुतमिच्छंस्तपस्तेऽपि यदुचक्र भयावहम् आराधयन् महादेवं लोहचूर्णमभक्षयत् ददौ वरं चतुष्टौ मे वर्षे तु 12 हरः
सन्तोषयामास च तं यवनेशो ह्यनात्मजः तद्योषित्सङ्गमाचास्य पुत्रो भूतलिसन्निभः तं कारयवनं नाम राज्ये स्वे यवनेश्वरः अभिषेच्यावनं यातो वज्राग्रगे कठोरसं सातवीर्यामधुरमत्ता पृथिव्यां बलिनो नृपान् अपृच्छा नारदस्तस्मै कथयामास यादवान् म्लेच्छकोटिसहस्राणां सहस्रेषोऽभिसंवृतः गजास्वरथसम्पन्नश्चकार परमुद्यमम् प्रयोऽस्वव्ययच्छिन्नं छिन्नयानो दिने दिने यदा वन्प्रतिसामरसो मैत्रेय मथुरापुरीं कृष्णोऽपि चिन्तयामास क्षपितं यादवं बलं यवनेन रणे गम्यं मागधस्य भविष्यति मागधस्य बलं क्षीणं सकाल यवनो बले हन्ते तद्देव मायान्तं यदूनां व्यसनं द्विधा तस्मात् दुर्गं करिष्यामि यदूनामरे दुर्जयम् स्त्रियोऽपि यत्र युद्धेषु किं पुनर्वृष्णिपुङ्गवा मयि मत्ते प्रमत्ते वा सुप्ते प्रवसतेऽपि वा यादवाभिर्भवं दुष्टा मा कुर्वन् त्वत्तयोर्धिका इति सञ्चित्य गोविन्दो योजनानां महोदधिं ययाचे द्वादशपुरीं द्वारकां तत्र निर्ममे महोद्यानां महावप्रां तथा काक्षकशोभितां प्रसादगृहसम्बन्धामिन्द्रमस्ते मरावतीं मधुरावासिनं लोकं तत्रानीय जनार्दनः आसन्ने कालयवने मथुरां च स्वयं ययौ बहिरावासिते सैन्ये मथुराया निरायुधः निर्जगाम च गोविन्दो ददर्श यवनश्च तम् स ज्ञात्वा वासुदेवं तं बाहुप्रहरणं नृपः अनुयातो महायोगेश्चेतोऽभिप्राप्यते न यः तेनानुयात कृष्णोऽपि प्रविवेश महागुहां यत्र शेते महावेद्यो मुचुकन्दो नरेश्वरः सोऽपि प्रविष्टो यवनो दृष्ट्वा सय्यागतं नृपम् आदेन ताडयामास मत्वा कृष्णं सुदुर्मतिः उत्थाय मुचुकुन्दोऽपि ददर्श यवनं नृपः दृष्टमात्रश्च तेनासो जज्ज्वाल यवनोऽग्निना तत्क्रोधजनेन मैत्रेयः भस्मीभूतस्य तत्क्षणात् स हि देवासुरे युद्धे गतो हत्वा महासुरान् निद्रा तस्मात् सुमहाकालं निद्रां बभ्रे वरं सुरान् प्रोक्तश्च देव संसुप्तं यस्त्वामुत्थापयिष्यते देहजेनाग्निना सद्य स तु भस्मी भविष्यति एवं दग्ध्वा तं पापं दृष्ट्वा च मधुसूदनं कस्त्वमित्याह सोऽप्याह जातोऽहं शशिनः कुले वसुदेवस्य तनयो यदुर्वंशः समुद्भवः मुचुकन्दोऽपि तत्रासो वृद्धगार्ग्य वचुस्मरत् संस्मृत्य प्रणिपत्येनं सर्वसर्वेश्वरं हरिं प्राह ज्ञातो भवान् विष्णुरंशत्वं परमेश्वरः पुरा गार्गेण कथितमष्टाविंशतिमे युगे द्वापरान्ते हरिर्जन्म यदुवंशी भविष्यति त्वं प्राप्तो न सन्देहो मर्त्यानाम प्रकारकृत् तथापि सुमहत्तेजो नालं सोढुमहं तव तथा हि सा जलाम्भोदा नादधीरतरं तव वाक्यं नमति चैवोर्विं युष्मत्पाद प्रतिष्ठिता देवासुरमहायुध्ये दैत्यसेना महाभटाः न सेहुर्मम तेजस्ते त्वयेजो न सहाम्यहम् संसारपतितस्तेको जन्तुस्त्वं शरणं परं प्रसीदत्वं प्रपर्तार्थे हरं नाशय मे शुभं त्वं पयोनिधयशैलसरितस्त्वं वनानि च मेदने गगनं वायुरापोऽग्निस्त्वं तथा मनः बुद्धिरव्याकृत प्राणेशस्त्वं तथा पुमान् पुंसा परतरं यच्च व्याप्य जन्म विकारवत् शब्दादिहीनमजरं ममेयं क्षयवर्जितम् अवृद्धिनाशं तद्ब्रह्म त्वमाद्यन्त विवर्जितम् त्वत्त्वमप्सरसा पित्रो यक्षगन्धर्वकिन्नरा सिद्धश्चाप्सरसस्त्यो च मनुष्या पशवखगा सरीसृपा मृगा सर्वे त्वत्त सर्वे महीरुहा यच्च भूतं भविष्यं च किञ्चिदत्र चराचरम् मूर्तामूर्तं तथा चापि स्थूलं सूक्ष्मतरं तथा तत्सर्वं त्वं जगत्कर्ता नास्ति किञ्चित् त्वया विना मया संसारचक्रेऽस्मिन् भ्रमता भगवन् सदा तापत्रयाभिभूतेन न प्राप्ता निवृत्ति क्वचित् दुःखान्येव सुखानेति मृगतृष्णा जलाशया मया नाथ गृहीतानि तानि तापाय मे भवन् राज्यमुर्विं बलं कोशो मित्रपक्षस्तथात्मजा भार्या भृत्यजनो ये च शब्दाद्या विषया प्रभो सुखबुद्ध्या मया सर्वं गृहीतमिदमव्ययम् परिणामे तदेवे स तापात्मकमभून्मम देवलोकगतिं प्राप्तो नाथ देवगणोऽपि मत्सहायः कामो भो शाश्वते कुत्र निवृत्तिः त्वामनाराध्य जगतां सर्वेषां प्रभवास्पदं शाश्वते प्राप्यते केन परमेश्वर निर्वृतिः
त्वन्माया मूढमनसो जन्म मृत्यु जरादिकन् अवाप्यतापन् पश्यन्ते प्रेतराजमनन्तरम् ततो निजक्रियासो ते नरके स्वत्ति दारुणम् प्राप्नुवन्ति नरा दुःखमस्तरूपवितस्तव अहमत्यन्ति विषये मोहितस्तव मायया मम त्वगर्वगर्तान्ता भ्रमामि परमेश्वरम् सोऽहं त्वां शरणम् अपारमप्रमेयम् सम्प्राप्ता परमपदं यतो न किञ्चित् संसार भ्रम परितापतप्तचेता निर्वाणे परिणताग्निमे साभिलाषः। इति श्रीविष्णुपुराणे पंचमे अंशे त्रयोविंशतितमोऽध्यायः। अथ चतुर्विंशतितमोऽध्यायः मुचकुंद का तपस्या के लिए प्रस्थान और बलराम जी की व्रज यात्रा। श्री पराशर उवाच इत्थं सुतस्तदा तेन मुचुकन्देन धीमता प्राहेश सर्वभूतानां मनादि निधनौ हरिः। श्री भगवान् उवाच यदा विवाञ्छिता दिनव्यान् गच्छ लोका नराधिप अव्याहत परेश्वर्यो मत प्रसादोपबृंहितः भुक्त्वा दिव्यान् महाभोगान् भविष्यसि महाकुले जाति स्मरो मत प्रसादात् ततो मोक्षमवाप्स्यसि। श्री पराशर उवाच इत्युक्त्वा प्रणिपत्येशं जगतामच्युतं नृपः गुहामुखाद् विनिष्क्रान्तः स ददर्शाल्पकान् नरान् तथा कलियुगं मत्वा प्राप्तं तप्तुं नृपस्तपः नरनारायणस्थानं प्रयो गन्धमादनम् कृष्णोपे घातहित्वारे मुपायेन हि तद्बलं जग्राह मथुरामेत्य हस्तस्वस्यन्दनुज्ज्वलम् आनीय चोग्रसेनाया द्वारवत्यां न्यवेदयत् पराभेभव निश्शङ्कं बभूव च यदोकुलम् बलदेवोऽपि मैत्रेय्या प्रशान्ताखिल विग्रहः ज्ञाति दर्शन सोत्कण्ठ प्रयो नन्दगोकुलम् ततो गोपाश्च गोपीश्च यथा पूर्वममित्रजित् तथैवाभ्यत्वत प्रेमा बहुमान पुरस्सरम् स्वकैश्चित् समपृक्त्वा काश्चिच्च परिसज्जते हास्यं चक्रे समं कैश्चित् गोपैर्गोपी जनस्तथा प्रियाण्यनेकान् वदन् गोपास्तत्र हलायुधम् गोप्यश्च प्रेम कुपिता प्रोचु सेव्या मथा परा गोप्य प्रपच्छुरपरा नगरे जनवल्लभः कचिदास्ते सुखं कृष्णश्चल प्रेमलवात्मकः अस्मश्चेष्टापवस्तन्नं कचित् पुरयोषितां सौभाग्यमानमधिकं करोति क्षणसौहृदः कचित् स्मरति न कृष्णो गीतानुगमनं कलम् अप्यसौ मातरं द्रष्टुं सकृद्दाप्यापि गम्यते अथवा किं तदालापे क्रियन्तामपरा कथा यास्यामस्तिभिर्नातेन विना अस्माकं भविष्यते पिता माता तथा भ्राता भर्ता बन्धो जनश्च किं सन्त्यक्तस्तत्र तेस्माभिर्रज्ञवर्तो स्थितो हि सः तथापि कश्चिदालापमिहागमः संश्रयम् करोति कृष्णो वक्तव्यं भवता रामनानृतम् दामोदरोऽस्तु गोविन्द पुरस्ते सत्यमानसः अपेत प्रेतिरस्मासु दुर्दश प्रेतिभातिनः। श्री पराशर उवाच आमन्त्रितश्च कृष्णेति पुनर्दामोदरेति च जः स्वस्वस्वरं गोप्यो हरिणा हतचेतसः सन्देशे सा मधुरै प्रेम गर्भेरगर्विते रामेण स्वासिता गोप्या कृष्णस्याति मनोहरे गोपेश्च पूर्ववद्राम परिहारस्य मनोहरा कथाश्चकार रेमे च सहते ब्रजभूमिषु। इति श्री विष्णुपुराणे पंचमे अंशे चतुर्विंशतितमोऽध्यायः। अथ पंचविंशतितमोऽध्यायः बलभद्र जी का ब्रज विहार तथा यमुनाकर्षण। श्री पराशर उवाच वने विचरस्तस्य सह गोपैर्महात्मनः मानुषच्छद्मरूपस्य शेषस्य धरणिधृतः निष्पादितो कार्यस्य कार्येणोर्वे च प्राण्यान् उपभोगार्थमत्यर्थं वरुणा प्राह वारुणीम् अभीष्टा सर्वदा यस्य मेदिरे त्वं महोजसः अनन्तस्योपभोगाय तस्य गच्छ मुदे शुभे। इत्युक्ता वारुणे तेन सन्निधानमथा करोत् वृन्दावन समुत्पन्ना कदम्बतरुकोटरे विचरन् बलदेवोऽपि मदिरागन्धमुत्तमम् आघ्राय मदिरातर्षमवापाथ वराननः ततः कदम्बत् सहसा मध्यधारां च लङ्गले पतन्ति वीक्ष मैत्रेय्या प्रयो परमाम्बुदम् पपोचा गोप गोपीभिः समुपेतो मुदान्वितः प्रगीयमानो ललितं गीतवाद्या विशारदे सामत्तोऽत्यन्त घर्माम्भ कणिका मौक्तिकोज्ज्वलः आगच्छ यमुने स्नातुमिच्छामीत्याह विह्वलः तस्य वाचं न देशातु मत्तोत्काम्यमवत्यवै न जगाम तथा क्रुद्धो हलं जग्राह लङ्गले गृहीत्वा तं हलान्तेन चकर्षं मदविह्वलः पापे न यासि गम्यतमिच्छाम्यनायत सा कृष्टा सहसा तेन मार्गं सन्त्यज्य निम्नगा यत्रास्ते बलभद्रोऽसो प्लावयामास तद्वनं शरीरेणे तदाभ्येत्य त्रास विह्वललोचना
प्रसीदेत्य प्रविद्राम मुञ्च मां मुसलायुधा ततस्तस्या सुवचन मा कर्ण्या सा हलायुधः सोऽब्रवीत् तव जानासि मम शौर्यबलान्यदे सोऽहं त्वां हलपातेन नयिष्यामि सहस्रधा श्रीपराशर उवाच इत्युक्तयाति सन्त्रासात् तया दद्या प्रसादितः भोगागे प्लाविते तस्मिन् मुमोचो यमुनां जलः ततस्नातस्य वैकान्ति रजायत महात्मनः अवतंसोत्पलं चारो गृहीत्वैकं च कुण्डलं वरुणप्रहितां चास्मै मालामम्लान पङ्कजं समुद्राभे तथा वस्त्रे नीले लक्ष्मीरयक्षतः कृतावतंसस तदा चारुकुण्डलभूषितः नीलाम्बरधरस्रग्वे शुशुभे कान्तिसंयुतः इत्थं विभूषितो रेमे तत्र रामस्तथा व्रजे मासद्वयेन यातश्च स्वपुनर्द्वारकां पुरीं रेवतीं नाम तनयां रेवतस्या महीपते उपयेमे बलस्तस्यां जज्ञाते निषठोन्मुखौ इति श्रीविष्णुपुराणे पञ्चमे अंशे पञ्चविंशतितमोऽध्यायः। अथ षड्विंशोऽध्यायः। रुक्मणीकाहरण। श्रीपराशर उवाच भीष्मककुण्डने राजा विदर्भ विषये भवत् रुक्मे तस्या भवत्पुत्रो रुक्मिणी च वरानना रुक्मिणीं चक्रमे कृष्ण साचितं चारुहासिनी न ददौ याचते चैनं रुक्मी द्वेषेण चक्रिणे ददौ च विशिशुपालाय जरासन्ध प्रचोदितः भीष्मको रुक्मिणा सार्धं रुक्मिणीमुरविक्रमः विवाहार्थं ततः सर्वे जरासन्ध मुखान्नृपाः भीष्मकस्य पुरं जग्मु शिशुपालप्रियेषिणः कृष्णोऽपि बलभद्रादिर्यदुभिः परिपालितः प्रयो कुण्डिलं द्रष्टुं विवाहं चैद्यभोभृतः शोभामिनी विवाहेतु तां कन्यां हतवान् हरिः विवक्षबारमासज्य रामादिष्वतबन्धुषु ततश्च पुण्ड्रकः श्रीमान् दन्तवक्रो विदुरथः शिशुपालजरासन्ध शाल्वाद्याश्च महीभृतः कुपितास्ते हरिं हन्तुं चक्रुरुद्योगमुत्तमम् निर्जिताश्च समागम्य रामाद्यर्यदपुङ्गवे कुण्डिनं न प्रवेक्ष्यामि हा हत्वा युधिकेश्वरः कृत्वा प्रतिज्ञां रुक्मे च हन्तुं कृष्णमनुद्रुतः हत्वा बलं सनागाश्वं पतितस्यन्दनसङ्कुलं निर्जिता पतितश्चोर्व्यां लीलयेव सचक्रेण निर्जित्य रुक्मिणं सम्यक् उपयेमे च रुक्मणिं राक्षसेन विवाहेन सम्प्राप्तां मधुसूदनः तस्यां जज्ञे च प्रद्युम्नो मदनाशं सवेद्यवान् जहार शम्बरो यं वै यो जगान च शम्बरम् इति श्रीविष्णुपुराणे पञ्चमे अंशे षड्विंशोऽध्यायः। अथ सप्तविंशतितमोऽध्यायः। प्रद्युम्नहरण तथा शम्बरकावध। श्रीमैत्रेय उवाच शम्बरेण हतो वीर प्रद्युम्न स कथं मुने शम्बर स महावीर्य प्रद्युम्नेन कथं हतः यस्तेन परिहतः पूर्वं स कथं विजगानतम् एतद्वितरता श्रोतुमिच्छामि सकलं गुरु। श्रीपराशर उवाच षष्ठेन्ने जातमात्रं तु प्रद्युम्नं सूतिका गृहात् मामे सहन्तेति मुने हतवान् कालशम्बरः हत्वा चिक्षेप चैवेनं ग्राहोत्रे लावणार्णवणे कल्लोलजनिता वर्ते सुघोरे मकरालये पातितं तत्र चैवोको मत्सो जग्राह बालकं नाम मारच तस्यापि जठराग्नि प्रदीपितः मत्स्यबन्ध्यश्च मत्स्योऽसो मत्स्यैरन्ये सह द्विजा घातितो सुरवर्याय शम्बराय निवेदितः तस्य मायावती नाम पत्नी सर्वगृहेश्वरी कारयामास सूदानामाधिपत्यमनिन्दिता दारिते मत्स्यजठरे सा ददर्शातिशोभनं कुमारं मनमथतरे दग्धस्य प्रथमङ्कुरं कोऽयं कथमयं मत्स्या जठरे प्रविवेशितः इत्येवं कौतुकाविष्टं तन्वीं प्राहाथ नारदः अयं समस्तजगतः स्थितिसंहारकारिणः शम्बरेण हतो विष्णुस्तनया सूतिका गृहात् क्षिप्तसमुद्रे मत्स्येन निर्गिणीस्तेति गृहं गतः नररत्नमिदं शुभ्रो विस्त्राब्धा परिपालय। श्रीपराशर उवाच नारदेनैव मुक्ता सा पालयामास तं शिशुं बाल्यादेवातिरागेण रूपातिशयमोहिता सा यदा यौवना भोगा भूषितो भुन्महामते साभिलाषा तदा सापि बभूव गजगामिनी मायावती तदौ तस्मै माया सर्वा महामुने प्रद्युम्नायानुरागन्धा तत्रस्थ हृदयक्षण प्रसज्जन्ते तन्तं प्राह सा काष्णीकमलक्षणां मातृत्वमपहायाद्या किमेवं वर्तते अन्यथा सा तस्मै कथयामास न पुत्रत्वं ममेति वै तनयं त्वामयं विष्णुर्हतवान् कालशम्बरः क्षिप्ता समुद्रे मत्स्यस्य सम्प्राप्तो जठरान्मया सा हि रोदिति ते माता कान्ताध्यापतिवत्सला। श्रीपराशर उवाच
इत्युक्त्वा शम्बरयुद्धे प्रद्युम्न स समावयत् क्रोधाकुले कृतमनो युद्धे च महाबलः हत्वा सैन्यमशेषं तु तस्य दैत्यस्य यादवः सप्तमायावतिक्रम्य मायां प्रयोज्येष्टमीं तया जगान तं दैत्या मायया कालशम्बरम् उत्पत्त्या च तया सार्ध मा जगाम पितोवरम् अन्तःपुरे निपतितं मायावत्या समन्वितं तं दृष्ट्वा कृष्णसङ्कल्पा बभूवो कृष्णयोषितः रुक्मिणी साधव प्रेम्णा सास्नदृष्टिरनन्दिता धन्या या खल्वयं पुत्रो वर्तते नवयौवने अस्मिन् वयसि पुत्रो मे प्रद्युम्नो यदि जीवते सभाग्या जननी वत्स सा त्वया का विभूषिता अथवा यादृश स्नेहो मम यावद्रिकस्ततः हरेरपत्यं सुव्यक्तं भवान् वत्सं भविष्यति। श्रीपराशर उवाच एतस्मिन्नन्तरे प्रातः सह कृष्णेन नारद अन्तःपुरचरां देवीं रुक्मिणीं प्राह हर्षयन् एष ते तनया सुप्रो हत्वा शम्बरमागतः हतो येन भवद्बालो भवत्या सोतिका गृहात् इयं मायावती भार्या तनयस्यासते सते शम्बरस्य न भार्येयं श्रूयतामत्र कारणम् मनमथे तु गते नाशं तद्बुद्ध्वपरायण शम्बरं मोहयामास मायारूपेण रूपिणी विहाराद्युपभोगेषु रूपं मायामयं शुभं दर्शयामास दैत्यस्य तस्येयं मदिरेक्षणा कामवतेर्न पुत्रस्ते तस्येयं दैतारतिः विशङ्का नात्र कर्तव्या सुश्रेयं तव शोभने ततो हर्षा समाविष्टो रुक्मिणी केशवो तदा नगरे च समस्ता सा साधु साध्वित्कभाषत चिरं नष्टेन पुत्रेण सङ्गतां प्रेक्ष्य रुक्मिणीम् अवाप विस्मयं सर्वद्वारवत्यान्तदा जनः। इति श्रीविष्णुपुराणे पञ्चमे अंशे सप्तविंशोऽध्यायः। अथ अष्टविंशोऽध्यायः रुक्मिकावध। श्रीपराशर उवाच चारुदेष्णं सुदेष्णं च चारुदेहं च वेद्यवान् सुषेणं चारुगुप्तं च भद्रचारुं तथा परम् चारुविन्दं सुचारुं च चारुं च बलिनाम्बरम् रुक्मिण्या जनयत्पुत्रां कन्या चारुमतिं तथा अन्याश्च भार्या कृष्णस्य बभूव सप्तशोभना कालेन्द्रे मित्रविन्दा च सत्या नग्नजिति तथा देवी जाम्बवती चापि रोहिणी कामरूपिणी मद्रराजसुता चान्या सुशीला शीलमण्डला सत्राजते सत्यभामा लक्ष्मणा चारुहासिनी षोडशान् सहस्राणि स्त्रीणामन्यानि चक्रिणः प्रद्युम्नोऽपि महावीर्यो रुक्मिण्यस्तनयां शुभां स्वयंवरे तां जग्राह साचितं तनयं हरेः तस्यामस्या भवत्पुत्नो महाबलपराक्रमः अनिरुद्धोर्निरुद्ध वीर्योदरनन्दिमः तस्यापि रुक्मिणः पौत्रीं वारयामास केशवः दौहित्राय ददो रुक्मी तां स्पर्धन्नपि चक्रिणा तस्या विवाहे रामद्या यादवा हरिणा सखा रुक्मिणो नगरं जग्मुर्नामा भोजकटं द्विजा विवाहे तत्र निर्वृत्ते प्राद्युम्नेस्तु महात्मनः कलिङ्गराज प्रमुखा रुक्मिणं वाक्यमब्रुवन् अनक्षजो हतीशूतो तथात्यावसनं महत् न जायामो बलं कस्मात् द्यूतेनेन महाबलम्। श्रीपराशर उवाच तथेते तानः नृपान् रुक्मी बलमदान्वितः सभायां सह रामेण चक्रे द्यूतं च वेतदा सहस्रमेकं निष्कारणं रुक्मिणा विजितो बलः द्युते पेपणे चान्यत् सहस्रं रुक्मिणा जितः ततो दशसहस्राणि निष्काणां पर्णमाददे बलभद्रो जयत्तानि रुक्मे द्यूता पिताम्बरः ततो जहास सुनवत् कलिङ्गाधिपतिर्द्विजा दन्ता विदर्शयन् मूढो रुक्मे चाह मदोद्धतः अविद्योऽयं मया द्योते बलभद्र पराजितः मुदे बाक्षा बले पान्दो यो वे मे नेक्षको विदान् दृष्ट्वा कलिङ्गराजान्तं प्रकाश दशनाननम् रुक्मिणं चापि दुर्वाक्यं कोपं चक्रे हलायुधः ततः कोपापरेतात्मा निष्ककोटिं समादते ग्लहं जग्राह रुक्मे च तदर्थेक्षानपातयत् अजयद्बलदेवस्त्वं प्राहुच्यैर्विजितं मया मयेति रुक्मे प्राहुच्यैरलिकोरेकलं बलः त्वयोक्तो गलसत्यं न मये सोन्मोदितः एवं त्वया चेद् विजितं न मया कथम्। श्रीपराशर उवाच अथान्तरिक्षे वाचुगे प्राह गम्भीरानन्दिने बलदेवस्ततं कोपं वर्धयन्ति महात्मनः जितं बलेन धर्मेण रुक्मिणा भासितं वृषा अनुक्त्वापि वच किञ्चित् कृतं भवति कर्मणा ततो बलसमुत्थाय कोपसंरक्तलोचनः जगानाष्टापदेनैव रुक्मिणं स महाबलः कलिङ्गराजं चादाय विस्फुरन्तं बलात्बलः बभञ्जातन्तान् कुपितो ये प्रकाशं जहाससः आस्पृश्य च महस्तम्भं जातरूपमयं बलः
जगानतान्ये तत्पक्षे भूभृता कुपितो भृशम् ततो हाहाकृतं सर्वं पलायन परं द्विजा तद्राजमण्डलं भेतं बभूव कुपिते बले बलेन निहतं दृष्ट्वा रुक्मिणं मधुसूदनः नोवाच किञ्चन मैत्रेयं रुक्मिणी बलयोर्भयात् ततो निरुद्धमादाय कृतदारं द्विजोत्तमः द्वारकामा जगामाथ यदुचक्रं च केशवः। इति श्रीविष्णुपुराणे पंचमे अंशे 28तमोऽध्यायः। अथ 39तमोऽध्यायः। नरकासुर का वध। श्रीपराशर उवाच द्वारवत्यं स्थिते कृष्णे शक्रस्त्रिभुवनेश्वरः आजगामाथ मैत्रेय मैत्रेरावत पृष्ठगः प्रविश्य द्वारकां सोऽथ समेत्य हरिणा ततः कथयामास दैत्यस्य नरकस्य विचेष्टितम् त्वया नाथेन देवानां मनुष्यत्वे प्रतिष्ठता प्रथमं सर्वदुःखानि नीतानि मधुसूदनः तपस्वेभ्यसनार्थाय सोरिष्टो धेनुकस्तथा प्रवृत्तो यत्स्तथा केशे ते सर्वे निहतास्त्वया कंस कुवलया पेडं पूतना बालघातिने नाशमनेतास्त्वया सर्वे येन्ये जगदुदप्रभा युष्मदो दण्ड सम्भूते परित्राते जगत्त्रये यज्वा यज्ञा सम्प्राप्ता तृप्तिं यान्तिं दिवौकसः सोऽहं सम्प्राप्तमाज्ञातो यन्निमित्तं जनार्दन तच्छ्रुत्वा तत्प्रतीकार प्रयत्नं कर्तुमर्हसि भौमोऽयं नरको नाम प्राग्ज्योतिषपुरेश्वरः करोते सर्वभूतानाम् उपघातं वरिन्दम देवसिद्धासुरादीनां नृपाणां च जनार्दनः हत्वा तु स्वसुरकन्या रुदे निजमन्दिरे छत्रं यस्तलिलस्रावे तज्जहार प्रचेतसः मन्दरस्य तथा शृङ्गं हतवानां मणिपर्वतम् अमृतस्रविणी दिव्ये मनमातो कृष्णकुण्डले जहार स्वसुरोदित्या वञ्छत्ते रावतं गजम् दुर्नीतमेतद् गोविन्दं मया तस्य निवेदितं यदत्र प्रतिकर्तव्यं मत्वयं परिमृश्यताम्। श्रीपराशर उवाच इति श्रुत्वा स्मितं कृत्वा भगवान् देवकीसुतः गृहीत्वा वासवं हस्ते समुतस्थो वरासनात् सञ्चेत्यागतमारोग्य गरुडं गगनेचरम् सत्यभामां समारोप्य ययो प्रज्योतिषं पुरम् आरुह्य रावतं नागं शक्रोपेत्र दिवं ययो ततो जगाम कृष्णश्च पश्यतां द्वारको समम् प्राग्ज्योते पुरुषस्यापि समन्ताच्छतयोजनम् आचितामोरवे पाशे क्षुरान्तर्भूद्विजोत्तमः तास्यच्छेदः रेपाशं छित्त्वा चक्रं सुदर्शनम् ततो मुरस्तमुत्तस्थो तं जगान च केशवः मुरन्यस्तनयान् सप्त सहस्रांस्तांस्ततो हरिः चक्रधाराग्निरिग्धारश्चकार शलभानिव हत्वा मुरं हयग्रीवं तथा पञ्चाजनं द्विजा प्राग्ज्योतिषपुरं धीमान् स्वरान् वा समुद्रवत् नरकेणासि तत्र भून् महासैन्यं संयुङ्गम कृष्णश्च यत्र गोविन्दो जग्ने दैत्यान् सहस्रशः सहस्रास्त्र वर्षन्तं मुचन्तं सा भौमनरकं बले छित्त्वा चक्रं द्विधा चक्रे चक्रे देते यचक्रः हते तु नरके भूमिर्गृहीत्वा दे कुण्डले उपतस्थे जगन्नाथं वाक्यं चेदमथा ब्रवीत् पृथिव्योवाच यदा पुत्रतां नाथ त्वया सुकरमूर्तिना त्वस्पर्श सम्भव पुत्रस्तदायं मय्यजायत सोऽयं त्वयैव दत्तो मे त्वयैव विनिपातितः गृहाणं कुण्डलेक्षे मे पालयामास च सन्ततिं भारावतारणाथाय ममैव भगवान्मिमम् अंशेन लोकमायाता प्रसाद सुमुख प्रभो त्वं कर्ता च विकर्ता च संहर्ता प्रभवप्यः जगतां त्वं जगद्रूपस्तूयतेच्युत किं तव व्याप्तर्व्याप्तं क्रियाकर्ता कार्यं च भगवान्यथा सर्वभूतात्मभूतस्य स्तूयते तव किं तथा परमात्मा च भूतात्मा त्वमात्मा चाव्ययो भवान् यथा तथा स्थितिर्नाथ किमर्थं ते प्रवर्तते प्रसेद सर्वभूतात्मा नरकेण तु यत्कृतं तत्क्षम्यतामदोषाय तत्सुतस्तान्निपातितः। श्रीपराशर उवाच तथेते चोक्त्वा धरणीं भगवान् भूतभावनः रत्नानि नरकावास जग्राह मुनिसत्तम कन्यापुरे स कन्यानां षोडशातुलविक्रमः शताधिकानि दद्रसे सहस्राणि महामुने चतुर्दष्ट्रान् गजांश्चाग्रान् षट्सहस्रांश्च दृष्टवान् कम्बोजानां तथाश्वानां नियुक्तान्येकविंशतिं ताकन्यास्तांस्तथा नागास्तानश्वान् द्वारकां पुरीं प्रापयामास गोविन्द सद्यो नरककिङ्करे दद्रशे वारुणं छत्रं तथैव मणिपर्वतम् आरोपयामास हरिर्गरुडे पतगेश्वरे आरोह्य च स्वयं कृष्ण सत्यभामा सहायवान् आदित्या कुण्डले दातुं जगाम त्रिदशालयम्। इति श्रीविष्णुपुराणे पञ्चमे अंशे 39तमोऽध्यायः। अथ 30तमोऽध्यायः। पारिजातहरण।
श्रीपराशर उवाच गरुडो वारुणं क्षत्रं तथैव मणिपर्वतं सभाव्यं च ऋषिकेशं लीलयैव वहन्ययौ ततः शङ्खमुपात्मा तस्मिन् स्वर्गद्वारगतो हरिः उपतस्तुस्तथा देवा सार्ग्यहस्ता जनार्दनम् सा देवैरर्चिता कृष्णो देवमातुर्निवेशनम् सताभ्रशिखराकारं प्रविश्य ददृशे दितिम् सा तां प्रणम्य शक्रेण सहते कुण्डलोत्तमे ददौ नरकनाशं च शशांसास्थे जनार्दनः तथा प्रेत्या जगन्माता धातारं जगतां हरिं तुष्टावादितिरव्यग्रा कृत्वा तत्प्रवणं मनः अदितिर्वाच नमस्ते पुण्डरीकाक्षा भक्तानामभयं कर सनातनात्मन् सर्वात्मन् भूतात्मन् भूतभावना प्रणेतरमनसो बुद्धिरिन्द्रियाणां गुणात्मकः त्रिगुणातीत निर्द्वन्द्व शुद्ध सत्त्व हृदि स्थितः सददीर्घात् निःशेष कल्पानां परिवर्जितः जन्मादिभिरः संस्पृष्ट स्वप्नादि परिवर्जितः संध्या रात्रिहो भूमिर्गगनं वायुरम्बुच हुताशनो मनो बुद्धिर्भूतादिस्त्वं तथाच्युतः सर्गस्थितिविनाशानां कर्ता कर्ते पतिर्भवान् ब्रह्म विष्णु शिवाख्याभिरात्ममूर्तेभिरीश्वरः देवा दैत्यास्तथा यक्षा रक्षासा सिद्धपन्नगाः कूष्माण्डाश्च पिशाचाश्च गन्धर्वा मानुजास्तथा पशवश्च मृगाश्चैव पतङ्गाश्च सरीसृपाः वृक्षगुल्मलता बह्वः समस्ता तृणजातयः स्थूला मध्यस्तथा सूक्ष्मा सूक्ष्मा सूक्ष्मतराश्च ये देहभेदा भवान् सर्वे ये केचित् पुर्गलाश्रयाः माया त्वमेव यज्ञाता परमार्थाते मोहिनी अनात्मन्यात्मविज्ञानं यया मूढो निरुध्यते अस्ते समिति भावोऽत्र यत्त्वमांसामुपजायते अहं ममेति भावो यत्प्रायेण विभावजायते संसारमातुरमायास्तवे तन्नाथ चेष्टितं ये स्वधर्मपरैर्नाथ नरैराधातितो भवान् ते तरन्त्यखिलामेतां मायामात्मा विमुक्तये ब्रह्माद्या सकला देव मनुष्यापशवस्तथा विष्णुमाया महावर्ता मोहन्दा समावृताः आराध्या त्वामभीप्स्यन्ते कामानात्मा भवक्षयम् यते ते पुरुषा माया सैवेयं भगवंस्तव मया त्वं पुत्रकामिन्या वैरिपक्षाय च आराधिनो न मोक्षाय माया विलसितं हि तत् कोपेनाच्छादनप्राया विंछाकल्पद्रुमादपि जायते यद पुण्यानां सोपराधस्वदोषजः तत्प्रसेदाखिल जगन् माया मोहकराव्ययः अज्ञानं ज्ञानसद्भावं भूतं भूतेश नाशय नमस्ते चक्रहस्ताय शङ्खहस्ताय ते नमः गदाहस्ताय ते विष्णो शङ्खहस्ताय ते नमः एतपश्यामि ते रूपं स्थूलचिह्नोपलक्षितं न जामे परमं यत्ते प्रसेद परमेश्वर श्रीपराशर उवाच अदित्यैवं स्ततो विष्णु प्राहस्याः सुरारिणं माता देवी त्वमस्माकं प्रसीद वरदा भव अदितिरुवाच एवमस्तु तथेच्छाते त्वमशेषे सुरासुरे अजेय पुरुषाव्याघ्र मर्त्यलोके भविष्यसि श्रीपराशर उवाच ततः कृष्णस्य पत्नीं च शक्रपत्न्या सह अदितिं सत्यभामा प्रणम्यः प्रसीदेते पुनः पुनः अदितिरुवाच मत्प्रसादान्नते शुभ्रो जरावैरूप्यमेव वा भविष्यत्यवनद्याङ्गिं सुचिरं नवयौवनम् श्रीपराशर उवाच अदित्यातो कृतानुज्ञो देवराजो जनार्दनं यथावत् पूजयामास बहुमान पुरस्सरम् सचे च सत्यभामायै पारिजातस्य पुष्करम् न दतो मानुषीं मत्वा स्वीयं पुष्पैरलङ्कृता ततो दरस कृष्णोऽपि सत्यभामा सहायवान् देवोद्यानानि हृद्यानि नन्दानादेनि सत्तमा ददर्श च सुगन्धाढ्यं मञ्जीर पञ्चधारिणं नित्याह्लादकरं ताम्र बालपल्लवशोभितं मध्यमाने मृते जातं जातरूपोपमत्वचं पारिजातं जगन्नाथ केशव केशिसूदनः तुतोष परमप्रेत्या तरुराज मनुत्तमं तं दृष्ट्वा प्राह गोविन्दं सत्यभामा द्विजोत्तमा कस्मान्न द्वारकामेश नीयते कृष्णपादपः यदि चेद्वच सत्यं त्वमर्त्यर्थं प्रयेति मे मद्गेह निष्कुटार्थाय तदयं नीयतां तरुः न ते जाम्बवते तादृग्भीष्टा न च रुक्मिणी सत्ये तथा तुमुक्युक्तं त्वया कृष्ण सकृत्प्रियं सत्यं तद्गति गोविन्दं नोपचार कृतं मम तदस्तु पारिजातोऽयं मम गेह विभूषणम् विप्रते पारिजातस्य केशपक्षेण मञ्जरीं सपत्नी मामहं मध्ये शोभेयमिति कामये श्रीपराशर उवाच इत्युक्त प्रहस्तेनं पारिजातं गरुत्मते आरोपयामस हरिस्तमोचुरवनरक्षिणः भोषचे देवराजस्य महसे तत्परिग्रहं पारिजातं न गोविन्द हर्तुमर्हसि पादपम् उत्पन्नो देवराजाय दत्तसोपे ददौ पुनः
महेशेषु महाभागा दिव्ये सच्चे कुतूहलात् सच्चे विभूषणार्थाय देवैरमृतमन्थने उत्पादितोऽयं नक्षे मे गृहीत्वैनं गमिष्यसे। देवराजो मुख प्रेक्षे यस्या तस्या परिग्रहम् मोढ्या प्रार्थयसे क्षेमे गृहीत्वैनं हि को व्रजेत्। अवश्यमस्ति देवेन्द्रो निष्कृतिं कृष्ण यास्यते व्रजोद्यतकरं शक्र मनुयास्यन्ति चामराः तदलं सकलैर्देवे विग्रहेण तवाच्युत विपाककट्युत्कर्म तन्न शंसति पंडिताः। श्रीपराशर उवाच इत्युक्ते तैरुवाचेतं सत्यभामाति कोपिने काशचे पारिजातस्य को वा शक्रसुराधिपः सामान्य सर्वलोकस्य यद्येषो मृतमन्थने समुत्पन्नस्तरो कस्मादेको गृह्णाति वासव यथा सुरा यथैवेन्दुर् यथा श्रीवानराक्षिणः सामान्य सर्वलोकस्य पारिजातस्तथा द्रुमः भर्तृबाहु महागर्वा दृढध्ये मनथो स्मसते तत्कथ्यतामलं शान्त्या सत्याहारयित् द्रुमम्। कथ्यतां च द्रुतं गत्वा पौलोम्यां वचनं मम सत्यभामा वदत्येतद्धते गर्भोक्तराक्षसम् यदि त्वं दयिता भर्तो यदि वस्य पतिस्तव मद्भर्तोरर्तो वृक्षं तत्कारय निवारणम् जानामि ते पतिं शक्रं जानामि त्रिदशेश्वरं पारिजातं तथाप्येन मानुषे हारयामि ते। श्रीपराशर उवाच इत्युक्त्वा रक्षिणो गत्वा सच्चा प्रोचुर्यथोदितं श्रुत्वा चोत्साहयामास सचे शक्रं सुराधिपम् तम समस्त देवानां सैन्ये परिवृतो हरिं प्रयो पारिजातार्थमिन्द्रो योद्धुं द्विजोत्तम तथा परिगनिस्त्रं स गदाशूला वरायुधाः बभूवस्त्रिदशा सज्जा शक्रे व्रजकरे स्थिते ततो निरीक्ष्य गोविन्दो नागराजो परिस्थितं शक्रं देव परिवारं युद्धाय समुपस्थितं चकार शंख निर्घोषं दिशशब्देन पूरयन् मुमोचाशर संघातान् सहस्रायुतशतान् ततो दिशो नभश्चैव दृष्ट्वा सरसते स्थितं मुमोचोस्त्रिदशा सर्वे ह्यस्त्रशास्त्राण्येकशः एकैकमस्त्रं शस्त्रं च देवैर्मुक्तं सहस्रशः चिच्छेदले लये वैशे जगतां मधुसूदनः पाशं सलिलराजस्य सम कृष्णोरगाशनः चकार खण्डशस्त्रञ्च्वा बालपन्नगदे भवत् यमेन प्रहितं दण्डं गदावृक्षेण खण्डितं पृथिव्यां पातयामास भगवान् देवकी सुतः शिबिकां च धनेशस्य चक्रेण तिलशो विभुः चकार शौरिकर्करकं च दृष्टे दृष्टहतोजसं नेतोऽग्नेशसे ततां बाणे द्रवितवस्वो दिशः चक्रविच्छिन्न शूलाग्रा रुद्रा भुवि निपातिताः साध्याभ्यस्वेथ मरुतो गन्धर्वाश्चैव सायके साङ्गिणां प्रेरितस्तेस्ताभ्यो निशल्मालितो लवत् गुरुत्मानपि तुण्डेन पक्षाभ्यां च नरङ्कुरे भक्तयांस्ताडयन् देवान् धारयंश्च चचारवे ततः शरसहस्रेण देवेन्द्र मधुसूदनौ परस्परं बवर्षाते धाराभिरवितो यतौ ऐरावतेन गरुडो योधे तत्र संकुले देवे समस्तयोधे शक्रेण च जनार्दनः भिन्नेष्वशेषबाणेषु शस्त्रेष्वेष्वत्वरन् जग्राह वासवो वज्रं कृष्णचक्रं सुदर्शनं ततो हाहाकृतं सर्वं लोकत्रयं द्विजसत्तमः वज्रचक्रकरो दृष्ट्वा देवराज जनार्दनौ क्षेत्रं वज्रमथेन्द्रेण जग्राह भगवान् हरिः नाममोच तदा चक्रं तिष्ठेति चाब्रवीत् प्रणष्ट वज्रं देवेन्द्रं गरुडक्षतवाहनं सत्यभामा प्रविद्वेरं पलायन परायणं त्रैलोक्ये सनते युक्तं सचे भरतोपलायनं परिजातस्त्रभोगात् त्वामुपास्येत सत्सचे कीदृशं देवराज्यं ते पारिजातस्त्रयुग्बलम् अपश्यामो यथा पूर्वं प्रणवाभ्यावगतां शचीम् अलं शक्रप्रयासेन न क्रीडां गन्तुमर्हसि नियतां पारिजातोऽयं देवा सन्तो गतव्यथा पतिर्गवाविलेपेन बहुमाना पुरस्तरं न ददर्श गृहं यातामुपचारेण मां शचे स्त्रीत्वा गुरुचित्ताहं स्वभर्तृश्लाघनत्परा ततः कृतवते शक्र भवता स विग्रहम् तदलं पारिजातेन परस्वेन हतेन मे रूपेण गर्विता सातृ भर्त्रा कास्त्रेण गर्विता। श्रीपराशर उवाच इत्युक्तो वै निवृत्ते देवराजस्तया द्विज प्राह चैनामलं चण्डे सख्युखे दोक्तिविस्तरे न चापे सर्गसंहारस्थितिकर्ताखिलस्य यः जितस्य तेन मे व्रीडा जायते विश्वरूपिणा यस्मात् जगत सकलमेतदनाद्यमद्या यस्मिन्यतश्च न भविष्यति सर्वभूतात् तेनोद्भव प्रलयपालन कारणेन व्रीडा कथं भवति देवि निराकृतस्य सकल भुवन सूर्ते मूर्तिरल्पाप सूक्ष्म विदत सकल वेदैर्ज्ञायते यस्य नान्ये तजमजमकृतमेषं शाश्वतं स्वेच्छमेनं जगदुपकृतिमत्या को विजेतुं समर्थः। एते श्री विष्णु पुराणे पंचमे अंशे 30ोऽध्यायः अथ 31तमोऽध्यायः। भगवान का
द्वारकापुरी में लौटना और 16,100 कन्याओं से विवाह करना। श्री पराशर उवाच संस्ततो भगवान् नित्यं देवराजेन केशवः रहस्य भगवान् गम्भीरम् उवाचेन्द्र द्विजोत्तम। श्रीकृष्ण उवाच देवराजो भवानिन्द्रो वयं मर्त्या जगत्पते क्षन्तव्यं भवते वेदमपराधं कृतं मम पारिजातस्तरुश्चायं नीयतामुचितास्पदं गृहीतोऽयं मया शक्र सत्यावचनकारणात् वज्रं चेतं गृहाणं त्वं यदत्र प्रहितं त्वया तवेवेतत्प्रहरणं शक्रवैरिविदारणम्। इन्द्र उवाच विमोहयसि मामेष मर्त्योऽहमिति किं वदन् जानीमस्त्वां भगवतो न तु सूक्ष्मविदो वयम् योऽसि सोऽसि जगत्त्राण प्रवृत्तो नाथ संस्थितः जगच्छल्य निष्कर्षं करोष्यासुरधूसदम् नीयतां पारिजातोऽयं कृष्णद्वारवतीं पुरीम् मर्त्यलोके त्वया त्यक्ते नायं संस्थास्यते भुवे देवदेव जगन्नाथ कृष्ण विष्णु महाभुज शङ्खचक्रगदापाणे क्षमस्वे तद्व्यतिक्रमम्। श्रीपराशर उवाच तथेत्युक्त्वा च देवेन्द्र मा जगामा भुवं हरिः प्रसक्ते सिद्धगन्धर्वे स्तूयमानं सुदर्शिभे ततः शङ्खमुपाध्माय द्वारकोपरि संस्थितः हर्षमुत्पादयामास द्वारकावासिनां द्विजा अवतीर्यात् गरुडात् सत्यभामा सहायवान् निष्कुटे स्थापयामास पारिजाताय वरुम् यमभ्येत्य सजन्नवः सर्वो जातिं स्मरति पूर्वकीम् वास्यते यस्य पुष्पोत्थ गन्धर्वोन्न पितृयोजनम् ततस्ते यादवः सर्वे देहबान्धान्यमानुषान् ददृशोपादपे तस्मिन् कुर्वन्तो मुखदर्शनम् किङ्किरः समुपानीतं हस्त्यश्वादे ततोधनम् विभज्य प्रददौ कृष्णो बान्धवानां महामतिः कन्या च कृष्णो जग्राह नरकस्य परिग्रहान् ततः काले शुभे प्राप्ते उपयेमे जनार्दनः ता कन्या नरकेणां सर्वतो या समाहृता एकस्मिन्नेव गोविन्द काले तासां महामुने जग्राह विधिवत् पाणिन् पृथुङ्गेः सुधर्मतः षोडशस्त्रे सहस्राणि शतमेकं ततोऽधिकम् तामन्तचक्रे रूपाणि भगवान् मधुसूदनः एकैकमेव ता कन्या मेनिरे मधुसूदनः ममेव पाणिग्रहणं मैत्रेयः कृतवान्यते निशासो च जगत्स्रष्टा तासां गेहेषु केशवः उवास विप्रसर्वासां विश्वरूपधरो हरिः। एते श्रीविष्णुपुराणे पञ्चमे अंशे 31तमोऽध्यायः। अथ 29तमोऽध्यायः भगवान का द्वारकापुरी में लौटना और 16,100 कन्याओं से विवाह करना। श्री पराशर उवाच संस्ततो भगवान् नित्यं देवराजेन केशवः रहस्य भाव गम्भीरम् उवाचेन्द्रं द्विजोत्तम। श्रीकृष्ण उवाच देवराजो भवानिन्द्रो वयं मर्त्या जगत्पते क्षन्तव्यं भवते वेदमपराधं कृतं मम पारिजाततरुश्चायं नीयतामुचितास्पदम् गृहीतोऽयं मया शक्र सत्यवाचनकारणात् वज्रं चेतं गृहाणत्वं यदत्र प्रहितं त्वया तवेवेतत्प्रहरणं शक्रवैरिविदारणम्। इन्द्र उवाच विमोहयसि मामेष मर्त्योऽहमिति किं वदन् जानीमस्त्वां भगवतो न तु सूक्ष्मविदो वयम् योऽसि सोऽसि जगत्त्राण प्रवृद्धो नाथ संस्थितः जगतः शल्य निष्कर्षं करोष्यासुरसूदनम् नीयतां पारिजातोऽयं कृष्णद्वारवतीं पुरीम् मर्त्यलोके त्वया त्यक्ते नायं संस्थाप्स्यते भुवे देवदेव जगन्नाथ कृष्ण विष्णु महाभुज शङ्खचक्रगदापाणे क्षमस्वे तद्व्यतिक्रमम्। श्रीपराशर उवाच तथेत्युक्त्वा च देवेन्द्र मा जगाम भुवं हरिः प्रसक्ते सिद्धगन्धर्वे स्तूयमानं सुरर्षिभिः तशङ्खमुपाध्माय द्वारकोपरि संस्थितः हर्षमुत्पादयामास द्वारकावासिनां द्विजा अवतीर्यात् गरुडात् सत्यभामा सहायवान् निष्कुटे स्थापयामास पारिजातं महातरुम् यमभ्येत्य जनः सर्वो जातिं स्मरति पूर्वकीम् वात्सते यस्य पुत्रोऽथ गन्धे नोर्विन्त्रयोजनम् ततस्ते यादवः सर्वे देहबन्धान्यमानुषान् तदृशोपादपे तस्मिन् कुर्वन्तो मुखदर्शनम् किञ्जरे सुसमाने तं हस्त्यास्वादे ततोधनम् विभज्य प्रददौ कृष्णो बान्धवानां महामतिः कन्याश्च कृष्णजग्राह नरकस्य परिग्रहान् ततः काले शुभे प्राप्ते उपयेमे जनार्दनः ता कन्या नरकेणां सर्वत्रेयो समाहताः एकस्मिन्नेव गोविन्दः काले तासां महामुने जग्राह विधिवत् पाणि पृथुगेः सुधर्मतः षोडशस्त्रे सहस्राणि शतमेकं ततोऽधिकम् तावन्ति चक्रे रूपाणि भगवान् मधुसूदनः एकैकमेव ता कन्या मेनिरे मधुसूदनः ममेव पाणिग्रहणं मैत्रेयः कृतवान्यते
निशासो च जगत्स्रष्टं तासां गेहेषु केशवः उवास विप्र सर्वासां विश्वरूपाद्धरो हरिः। इति श्री विष्णुपुराणे पंचमे अंशे 31तमोऽध्यायः। अथ 32तमोऽध्यायः। उषा चरित्र। श्री पराशर उवाच प्रद्युम्नाद्य हरे पुत्रा रुक्मिण्यां कथितास्तव भानुभौमेरिकाद्यांश्च सत्यभामा व्यजायत दीप्तिमत्ताम्रपक्षाद्या रोहिण्यां तनया हरेः बभूवुर्जाम्बवत्यां च संवाद्या बलशालिनः तनया भद्रविन्नाद्या नाग्नजित्यां महाबलाः संग्रामजित प्राधानस्तु सैव्यायां च हरिस्सुताः वृकाद्याश्च सुतां मात्रां गात्रवत् प्रमुखान् सुतान् अवाप लक्ष्मणपुत्रान् कालिन्द्याश्च श्रुतादयः अन्यासां चैव भार्याणां समुत्पन्नानि चक्रिणः अष्टायुतानि पुत्राणां सहस्राणि शतं तथा प्रद्युम्न प्रथमस्तेषां सर्वेषां रुक्मिणी सुतः प्रद्युम्नादनिरुद्धो भद्रमापाचरायत अनिरुद्धो रणे रुद्रो भले पौत्रे महाबलः उषां बाणस्य तनयामुपये मे द्विजोत्तमः यत्र युद्धमबुद्धोरं हरिशङ्करयोर्महत् छिन्नं सहस्रं बाहूनां यत्र बाणस्य चक्रिणा। श्रीमैत्रेय उवाच कथं योद्धामभूद्ब्रह्म पुन्नास्ते हरकृष्णयो कथं क्षयं च बाणस्य बाहूनां कृतवान् हरिः एतत् सर्वं महाभागा मम ख्यातुं त्वमर्हसि मत्कौतूहलं जातं कथा श्रोतुमिमां हरेः। श्री पराशर उवाच उषा बाणस्तुता विप्रा पार्वतीं सह शम्भुना क्रीडन्ते मुपलक्ष्योच्चे स्पृह चक्रे तदाश्रयां तत्सकलचित्तज्ञा गौरेतामाह भामिनीम् अलमर्थार्थतापेन भर्त्रा त्वमपि संसते इत्युक्ता सा तया चक्रे कदेति मतिमात्मनः को वा भर्ता ममेत्याह पुनस्तामाह पार्वते। पार्वत्यो उवाच वैशाख शुक्लद्वादश्यां स्वप्ने योभे भवन्तव करिष्यति सते भर्ता राजपुत्रे भविष्यते। श्री पराशर उवाच तस्यां तथा बुषा स्वप्ने तथा देवा समीरितं तथैवा विभवं चक्रे काचिद् रागं च सत्रसा तथा प्रबुद्धा पुरुषा मपश्यन्ते समुत्सुका क्व गतोऽसि निर्लज्जा मत्रे योक्तावती सखीं बाणस्य मन्त्रे कुम्भाक चित्रलेखा ततत्सुता तस्या सख्या भवत्सा च प्राह कोऽयं त्वयोच्यते यदा लज्जा कुलानास्ते कथयामास सा सखे तदा विश्वासमानेय सर्वमेवाभ्यवादयत् विदितार्थो तथामाह पुनश्चोषा यथोदितं देव्या तथैव तत्प्राप्तो योऽयुपायं कुरुष्वतम्। चित्रलेखोवाच दुर्विज्ञेयमिदं वक्तुं प्राप्तुं वापि न शक्यते तथापि किञ्चित् कर्तव्यमुपकारं प्रिये तव सप्ताष्टदिनपर्यन्तं तावत् काल प्रतीक्षताम् इत्युक्त्वाभ्यन्तरं गत्वा उपायं तमथाकरोत्। श्री पराशर उवाच तथा पटे सुरान् दैत्यान् गन्धर्वाश्च प्रधानतः मनुष्याश्च विलेख्यास्ते चित्रलेखा विदर्शयत् अपास्य सा तु गन्धर्वास्तथोरगसुरास्तुतान् मनुष्येषु ददौ दृष्टिं ते स्वप्यन्धकवृष्टिषु कृष्णरामो विलोक्यासीत् शुभ्रुलज्जा जडेव सा प्रद्युम्न दर्शने व्रीडा दृष्टिं निन्यन्यतो द्विजा दृष्टिमात्रे तथा कान्ते प्रद्युम्नस्तनये द्विजा दृष्ट्वात्यर्थविलासिन्या लज्जा क्वापि निराकृता सोऽयमित्युक्ते तया सा योगगामिनी चित्रलेखान् प्रविद्येन मुषां बाणस्तुतां तदा। चित्रलेखोवाच अयं कृष्णस्य पौत्रस्ते भर्ता देव्या प्रसादितः अनिरुद्ध इति ख्यात प्रख्यात प्रियदर्शनः प्राप्नोषि यदि भर्तारमिमं प्राप्तं त्वयाखिलं दुष्प्रवेशा पुरे पूर्वं द्वारका कृष्णपालिता तथापि यत्न भर्तार मानहिष्यामि ते सखे रहस्यमेतद् वक्तव्यं न कस्यचिदपि त्वया अचिरादागमिष्यामि सहस्वाविरहं मम ययो द्वारवतीं चोषां समाश्वास्य तदा सखीम्। इति विष्णुपुराणे पंचमे अंशे 32तमोऽध्यायः। अथ 33तमोऽध्यायः। श्री कृष्ण और बाणासुर का युद्ध। श्री पराशर उवाच बाणोपेपणिपत्याग्रे मैत्रेय्याः त्रिलोचनम् देवबाहुः सहस्रेण निर्विण्णोऽस्यामहं विना कश्चिन् ममेषां बाहूनां साफल्यजनकोरणः भविष्यति विना युद्धं भाराय मम किं भुजे। श्रीशङ्कर उवाच मयूरध्वज भङ्गस्ते तदा बाणं भविष्यति पिशितासे जनानन्दं प्राप्स्यसे त्वं तदारणम्। श्रीपराशर उवाच तथा प्रणम्य वरदं शम्भुमभ्यागतो गृहं स भग्नं ध्वजमालोक्य हृष्टो हर्षं पुनर्ययौ एतस्मिन्नेव काले तु योगविद्याबलेन तम् अनिरुद्धमथानिन्ये चित्रलेखावरप्सरा कन्यातापुरमभ्येत्य रममाणं सहोसया विज्ञाय रणिनो गत्वा संससुद्धत्य भूपते
व्यादिष्टं किङ्कराणां तु सैन्यं तेन महात्मना जगान परिगं घोरमादाय परवीरः हतेषु तेषु बाणोऽपि रतस्तस्य त्वदुद्यतः युध्यमानो यथाशक्ति यदुबेरेण निर्जितः मायया युधे तेन स तदा मन्त्रचोदितः ततस्तं पन्नगास्त्रेण बबन्ध यदुनन्दनं द्वारवत्यं कुयातो सा वनिरुद्धेति जल्पिताम् यदूनामाचक्षेतं बन्धं बाणेन नारदः तं शोणितपुरं नेतं श्रुत्वा विद्यादिदग्धया योषिता प्रत्ययं जग्मुर्यादवानां मरेरिते ततो गरुडमारोग्य स्मृतमात्रं गतं हरिः बलप्रद्युम्न सहितो बाणस्य प्रयो पुरम् पुरप्रवेशे प्रमथैर्युद्धमासेन महात्मनः ययो बाणपुराभ्यासं नीत्वा तान् संख्ययं हरिः ततस्त्रैपादत्रिस्त्रीराज्वरो महेश्वरो महान् बाणरक्षार्थमभ्येता युयुधे साङ्गधन्वना तद्स्पर्श सम्भूता कृष्ण सङ्गसङ्गमात् अवाप बलदेवो विश्रममामील्यदक्षिणः ततस्ता युद्धमानस्तु सह देवेन शङ्गिणां वैष्णवेन ज्वरेणासु कृष्णदेहा निराकृतः नारायण भुजाघाता परपेटन विब्बलं तं व्यक्षक्षमतामासत् इत्याह देव पितामहः ततश्च क्षान्तमेवेति प्रोच्यतं वैष्णवज्वरम् आत्मन्येव लयं निन्ये भगवान् मधुसूदनः ज्वर उवाच मम त्वया समं युद्धं ये स्मरेन् सन्ति मानवाः विजरास्ते भविष्यन्तीत्युक्त्वा चैनं ययोज्वरः ततो ग्रे भगवान् पञ्च जित्वा नीता च क्षयं दानवालां पडं कृष्ण चूर्णयामास लीलया ततस्तः समसैन्येन दैतेयानां बले स्तुतः युयुधे शङ्करश्चैव कार्तिकेयश्च शौरिणा हरिशङ्करयोर्युद्धमतेवासित्तु दारुणम् चक्षुभोस्तकलालोका शस्त्रास्त्रान् सुप्रवर्तिता प्रलयोयमशेषस्य जगतो नूनमागतः मेनिदे त्रिदशास्तत्र वर्तमाने महारणे जिम्बकास्त्रेण गोविन्दो जृम्भयामास शङ्करम् तथा प्रणेशुरदैतेय प्रमथाश्च समन्ततः त्रिम्बा विभूतस्तु हरे ततोपस्थ उपाविशत् न शशाक ततो योद्धुं कृष्णेन क्लिष्टकर्मिणा गरुडक्षत्रजवाहश्च प्रद्युम्नास्त्रेण पीडितः कृष्णहुङ्कार निर्धूत शक्तिश्चापययो गुहः कुम्भिते शङ्करे नष्टे दैत्यसेने गुहे जिते नीते प्रमथ सैन्ये च शङ्क्यं शाङ्कधन्वना नन्दिन सङ्गृहीत्वा स मतिरूढो महारथम् बाणस्तत्राययो योद्धुं कृष्णकाष्णी बले सह बलभद्रो महावेद्यो बाणसैन्यमनेकदा विव्याध प्राणे प्रभस्य धर्मतश्च पलायतः आक्रेश्यलाङ्गलाग्रेण मुसलेन सुताडितं बलं बलेन दृष्टस्य बाणो बाणश्च चक्रिणा तथा कृष्णेन बाणस्य युद्धमासीत् सुदारुणम् समस्य तोरिसोदिङ्गान् कारत्राण विभेदिनः कृष्णचिच्छेद बाणस्तान् बाणेन प्रहिताञ्छितान् विव्याध केशवं बाणो बाणं विव्याध चक्रधिक् मुमुचाते तदस्त्राणि बाणकृष्णो जिगीषया परस्परं क्षतिकरो लाघवानदिशं द्विजा विद्यमानेषु शेषेषु सरेष्वस्त्रे च सीदते प्राचुर्येण ततो बाणं हन्तुं चक्रे हरिविमनः ततोर्काशत संगात् तेजसा सदृशद्युतिः जग्राहदेत चक्रारिर्हरिश्चक्रं सुदर्शनम् मुञ्चतो बाणनाशाय ततश्चक्रं मधुद्विषः नग्नादेते यविद्याभूत् कोटरे पुरतो हरे तामग्रतो हरिर्दृष्ट्वा मीलिताक्षा सुदर्शनम् ममोच बाणमुद्देश्य छेतुं बाहुव्यवन्निप क्रमेण तत्त्वबाहूनां बाणस्याच्युत चोदितं छेदं चक्रे सुरापाशस्त्रोगः पक्षपात्रितम् छिन्ने बाहुवने तत्त्वं करस्थं मधुसूदनः मुमुक्षुर्बाणनाशाय विज्ञातस्त्रिमुदद्विषा समुत्पेत्याह गोविन्दं सामपूर्वमुपापतेः विलोक्य बाणं दोर्दण्डच्छेदाश्रिक्साववर्षिणम् श्रीशङ्कर उवाच कृष्ण कृष्ण जगन्नाथ जाने त्वां पुरुषोत्तमम् परेशं परमात्मानं मनादे निधनं हरिं देवर्तेयङ्गमनुष्येषु शरीरग्राहणात्मिका लीलेयं सर्वभूतस्य तव चेष्टोपलक्षणा तत्प्रसेदात् भयं दत्तं बाणस्यास्य मया प्रभो तत्त्वज्ञानानृतं कार्यं यन्मया व्यावृतं वचः अस्म संश्रयतृप्तो नापराधे तवाव्ययः मया दत्तवरो दैत्यस्तस्त्वां क्षमाम्यहम् श्रीपराशर उवाच इत्युक्त्वा प्राह गोविन्द शूलपाणिं उमापतिं प्रसन्नवदनो भूत्वा गतामरसो सुरं प्रति श्रीभगवानुवाच युष्मद्दत्तवरो बाणो जीवतामेष शङ्कर त्वद्वाक्य गौरवादेतन मया चक्रं निवर्तितं त्वया यदभयं दत्तं तदत्तमखिलं मया मत्तो भेविनिमत्मानं द्रष्टुमर्हसि शङ्करम् योऽहं सा त्वं जगच्चेदं सदैवासुरमानुषम् मयो नान्यदेशेशं यत्तत्त्वं ज्ञातुमर्हसि अविद्यमानो मोहितात्मान प्रवृषा भिन्नदर्शिनः वदन्ति भेदं पश्यन्ते चावयोरन्तरं हरः प्रसन्नोऽहं गमिष्यामि त्वं गच्छ वृषभध्वज श्रीपराशर उवाच
इत्युक्त्वा प्रयो कृष्ण प्राद्युम्न मिर्यतस्तिष्ठते तद्वन्द्वफणिनो नेशुर्गरुडानि निलपोत्थिता ततो निरुद्धमारोप्य सपत्नीकं गरुत्मते आजगमुर्द्वारकं राम काष्णिदामोदरापुरीम् पुत्रपौत्रे परे वृत्तस्तत्र रेमे जनार्दनः देवेभ्यः सततं विप्र भूभारतरणिक्षया इति श्रीविष्णुपुराणे पञ्चमे अंशे 33तमोऽध्यायः अथ 34तमोऽध्यायः पौण्ड्रकवध तथा काशीदहन। श्रीमैत्रेय उवाच चक्रे कर्म महक्षौरे बिभ्राणो मानुषीं तनुम् जिगाय शक्रं शरवं च सर्वान् देवाश्च लीलया यच्चान्यद्धरकरोत्कर्मं दिव्यचेष्टा विघातकृत् तत् कथ्यतं महाभागा परम कौतूहलं हि मे। श्रीपराशर उवाच गदतो मम विप्रसे श्रूयतामिदमादरात् नरावतारे कृष्णेन दग्धा वाराणसी यथा पौण्ड्रको वासुदेवस्तु वासुदेवो भवद्भुवेः अवतीर्णस्तमित्युक्तो ज्ञाने ज्ञानमोहिते समेने वासुदेहोऽहम् अवतीर्णो महीतले नष्टस्मृति ततः सर्वं विष्णुचिह्नमचीकरत् दूतं च प्रेषयामास कृष्णाय सुमहात्मने त्यक्त्वा चक्रादिदं चिह्नं वदेयं नाम चात्मनः वासुदेवात्मकं मूढ त्यक्त्वा सर्वमशेषतः आत्मानो जीवितार्थाय ततो मे प्रणतिं व्रज इत्युक्त्वा सम्प्रहस्तेनं दूतं प्राह जनार्दनः निश्चिन्नमहं चक्रं समुतस्ते त्वयेति वै वाच्या पौण्ड्रको गत्वा दूतवचो मम ज्ञातस्तद्वाक्य सद्भावो यत् कार्यं त्वद्विधीयताम् गृहीत चिन्नवेषोऽहं मागमिष्यामि ते पुरम् अस्रक्ष्यामि तत्तक्रं निजचिह्नमसंशयम् आज्ञापूर्वं च यदिदं आगच्छेति त्वयोदितं सम्पादयिष्येष्वस्तुभ्यं समागम्य विलम्बितं शरणं ते समभ्येत कर्तास्मि नृपते तथा यथा त्वत्तोभयं भूपो न मे किञ्चित् भविष्यते। श्रीपराशर उवाच इत्युक्ते प्रगते दोते संस्मृत्याभ्यगतं हरिः गुरुमन्तमथारोग्य त्वरितस्तत्पुरं ययौ ततस्थो केशवोद्योगं श्रुत्वा काशे पतिस्तदा सर्वसैन्यपरिवार काष्णिग्राह उपाययौ ततो बलेन महता काशीराजा बलेन च पौण्ड्रको वासुदेवोऽसौ केशवाभिमुखो ययौ स्वदर्श हरिर्दौरा दुरासन्द्यते स्थितिम् चक्रहस्तं गदाशाङ्ग बाहुं पाणिकताम्बुजं स्रग्धरं पेतवसनं सुपर्णरचितध्वजं वक्षस्थले कृतं चास्य श्रीवस्तं ददृशे हरिः किरीटकुण्डलधरं नानारत्नोपशोभितं तं दृष्ट्वा भावगम्भीरं जहास गरुडध्वजा युधे च बलेनास्य हस्त्यश्वबलिनां द्विजा निःसृतास्तद्गदाशूल शक्तिकारमुकशालिना क्षणेन शाङ्गनिर्मुक्ते शशीरे विदारणे गदा चक्रनिपातश्च सूदयामास तद्बलं काशीराजबलं चैव क्षयं नीत्वा जनार्दनः उवाच पौण्ड्रकं मूढम् आत्मचिह्नोपलक्षितम्। श्रीभगवानुवाच पौण्ड्रकोक्तं त्वया यत्तो धूतवक्त्रेण मम प्रति संसृजेत चिह्नानि ततो सम्पादयाम्यहम् चक्रमेतत् समुत्सृष्टं गदेयं ते विसर्जिता गुरुत्माने स चोत्सृष्टा समासो हते ध्वजम्। श्रीपराशर उवाच इत्योच्चार्य विमुक्तेन चक्रेणासो विदारितः पातितो गतया भग्नो द्विजस्श्च गुरुत्मता ततो हाहाकृते लोके काशीपुर्यधिपौ बले युयुधे वासुदेवेन मित्रस्यापचितो स्थितः तथा शाङ्गाधनुर्मुक्ते स्थित्वा तस्य शिरःशरे काशीपुर्यां सचिक्षेप कुर्वन् लोकस्य विस्मयम् हत्वा तं पौण्ड्रकं शौरे काशीराज्यं च सानुगम् पुनर्द्वारवतीं प्राप्तो रेमे स्वर्गगतो यथा तच्छिरापतितं तत्र दृष्ट्वा काशीपते पुरे जना किमेतदित्याह छिन्नं तेनेन विस्मितः ज्ञात्वा तं वासुदेवेन हतं तस्य सुतस्ततः पुरोहितेन सहितस्तोषयामास शङ्करम् अविमुक्ते महाक्षेत्रे तोषितस्तेन शङ्करः वर्णं प्रणेष्वतेति तदा तं प्रोवाच नृपात्मजम् स बभ्रे भगवन् कृत्या पितुर्हन्तुं वधाय मे समुतिष्ठतु कृष्णस्य तत्प्रसादान् महेश्वरः। श्रीपराशर उवाच एवं भविष्यतीत्युक्ते दक्षिणग्नेरनन्तरं महाकृत्या समुत्तस्थो तस्ते वाग्निर्विनाशिने तच ज्वालाकरालास्य ज्वलके सत्पालिका कृष्ण कृष्णेति कुपिता कृत्या द्वारवतीं ययौ तामवेक्ष्य जनस्त्रासा विद्वलोचनो मुने ययो शरणं जगतां शरण्यं मधुसूदनं काशीराजसुतेनेयं माराध्य वृषभध्वजम् उत्पादिता महाकृत्ये गमगम्याश्च चक्रिणा जहि कृत्यामिमामुग्रां ज्वन्निज्वाला जटाकलां चक्रमुत्सृजत्मुक्षेषु क्रीडासक्तेन लीलया तदग्निमालजाटिल्य ज्वालोद्गारातिभीषणाम् कृत्या मनुजमागासु विष्णुचक्रं सुदर्शनम् चक्रप्रताप निर्दग्धा कृत्या माहेश्वरी तदा ननाश वेगनी वेगा तदाप्यनुजगामताम् कृत्या वाराणसीमेव प्रविवेश त्वरान्विता
विष्णुचक्र प्रतिहत प्रभाव मुनिसत्तम तथाकाशे बलं भोरे प्रमथानं तथा बलं समस्त शस्त्रास्त्रयुतं चक्रास्याभिमुखं ययौ शस्त्रास्त्रमोक्ष चतुरं दग्ध्वा बलबलोत्मोजसा कृत्या गर्भामशेषां तं तदा वाराणसीं पुरीं शम्भो वृद्भृत्य पौरान्तो शाश्वतातङ्गमान्नवाम् अशेष गोष्ठकोशां तां दुनिरीक्षां सुरैरपि ज्वाला परिष्कृताशेष गृह प्राचार चत्वरां ददाह तद्धरेश्चक्रं सकलामेव तां पुरीम् अक्षिणामरसमत्युग्र साध्य साधन सस्पृहम् तच्चक्रं स्फुरद्दीप्तिं विष्णोरभ्यार्ययौ करम् एते श्री विष्णु पुराणे पंचमे अंशे 34तमोऽध्यायः। अथ 35तमोऽध्यायः। सांब का विवाह। श्री मैत्रेय उवाच भूय एवाहमिच्छामि बलभद्रस्य धीमतः श्रोतुं पराक्रमं ब्रह्मन् तन्मयाख्यातुमर्हसि यमुनाकर्षणादेने श्रुतानि भगवन्मया तदकथ्यत महाभाग यदनत्य कृतवान् बलः। श्रीपराशर उवाच मैत्रेय श्रूयतां कर्म यद्रामेणाभवत्कृतम् अनन्तेन प्रमेयेन शेषेण धरणी धृता सुयोधनस्य तनयां स्वयंवर कृतक्षणां बलादत्तावतन्वेरं साम्भोजाम्बवती सुतः ततः क्रुद्धा महावीर्या कर्णदुर्योधनादयः भीष्मद्रोणादयश्चैनं बबन्धुर्युधिनिर्जितं तच्छ्रुत्वा यादवाः सर्वे क्रोधं दुर्योधनादिषु मैत्रेय चक्रुकृष्णश्च तानि हन्तुं महोद्यमम् तान्निवाद्य बलप्राह मदलोलकलक्षरम् मोक्ष्यन्ति ते मदवचनाद्यास्यामेको हि कौरवान्। श्रीपराशर उवाच बलदेवस्ततो गत्वा नगरं नागसाह्वयम् बाह्योपवन मध्ये भुन्न विवेश च तत्पुरम् बालमागतमाज्ञाय भूपा दुर्योधनादयः गामध्यमुदकं चैव रामाय प्रत्यवेदयन् गृहीत्वा विधिवः सर्वं ततस्तानाः कौरवान् अज्ञापयत्युग्रसेन साम्बमासो विमुञ्चत तस्तद्वच्चनं श्रुत्वा भीष्मद्रोणादयो नृपाः कर्णदुर्योधनाद्याश्च चक्षुर्द्विजसत्तमः ऊचुश्च कुपिताः सर्वे भाविकाद्याश्च कौरवाः अराज्यार्हं यदो वर्षमवेक्ष मुसलायुधम् भो भो किमेतद्भवता बलभद्रेरितं वचः।